ताज़ा तरीन अपलोड्स की नोटिफिकेशन हासिल करने के लिए हमारे चैनल को सब्सक्राइब करें और साथ में दिए गए घंटी के निशान को दबाना ना भूलें। श्रांतो तिच्छुत्परेतो विकुक्षरेकं शशमभक्षयत् शेषं च मांसमानीय पित्रे निवेदयामास। इक्ष्वाको कुलाचार्यो वसिष्ठस्तत्प्रोक्षणाय चोदिता प्राह अलमनेन मध्येन माशेन दुरात्मना तव पुत्रेणेतान् मासान् समुपहतं यतो नेन शशो भक्षितः। ततश्चासो विमुक्षि गुरुर्वै मुक्ता शशाद संज्ञामवाप पित्रा च परित्यक्तः। पितरयो परते चासावखिलामेतां पृथिवीं धर्मता शशास। शशादस्य तस्य पुरञ्जयो नाम पुत्रो अभवत्। तस्तेदं चान्यत् पुरा हि त्रेतायां देवासुरयुद्धमति भीषणमभवत्। तत्र जातिबलिभिरसुरैरमरा परिजास्ते भगवन्तं विष्णुमाराधयाञ्चक्रो प्रसन्नश्चक्र देवानाम् अनादिनिधनो खिल जगत्पारायणो नारायण प्राह। ज्ञातमेतन्मया युष्माभिर्यद विलसितं तदर्थमिदं श्रूयतां। पुरञ्जयो नाम राजरसे शशादस्यातनयः क्षत्रियवरो यस्तस्य शरीरे हम मंशेन स्वयमेवावतीर्य तान् शेषान् असुरान् निहनिष्यामि। तद्भवद्भिः पुरञ्जयो असुरवधार्थम् उद्योगं कार्यतामिते। एतच्च श्रुत्वा प्रणम्य भगवन्तं विष्णुममराः पुरञ्जयन् सकाश मा जगमुरुच्युश्चैनं भो भो क्षत्रियवर्यास्माभिरभ्यर्थितेन भवतास्माकं मराते वदोद्यतानां कर्तव्यं सहायमिच्छामस्तद्भवता अस्माकम् अभ्यागतानां प्रणयभङ्गो न कार्य इत्युक्तः पुरञ्जयः प्राह। त्रैलोक्यनाथो योऽयं युष्माकमिन्द्रः शतक्रतुरस्य यद्यहं स्कन्दाधिरूढो युष्माकमरातिभिस्तः योऽस्येतदहं भवतां सहायस्याम्। इत्याकरण्य समस्त देवेन्द्रियेण च बाणमित्येवं समन्वीप्सितं। ततश्च शतक्रतोर्विश्वरूपं धारिणः ककुति स्थितोति रोष समन्वितो भगवतश्चराचर गुरोरच्युतस्य तेजसाप्यायितो देवासुरसंग्रामे समस्तानेवासुरान् निजगान्। यतश्च वृषभ ककुति स्थितेन राज्ञा दैतेयबलं निषोदितं तश्चासो काकुत्स्थसंज्ञामवाप। काकुत्स्थस्याप्येनाया पुत्रो अभवत् पृथुरनेन सह पृथुर्विष्टरास्व। तस्यापि चान्द्रो यौवनास्व चान्द्रस्य तस्य यौवनास्वस्य शावस्तयः पुरे शाश्वतीं निवेशयामास। शावस्तस्य बृहदश्वः तस्यापि कुवलयाश्वः यो सावदुस्कस्य महर्षेरपकारिणं धुन्दुनाम सुरं वैष्णवेन तेजसाप्यायतः पुत्रसहस्रैरेकविंशतिभिः परिवृतो जगान धुन्दुमार संज्ञामवाप। तस्य च तनया समस्ता एवं धुन्दुमुख निःश्वासाग्निना विप्लुष्टा निवेशो दृढाश्व चन्द्राश्व कपिलाश्वश्च त्रयः केवलं शेषिताः। दृढाश्वादश्वः तस्माच्च निकुम्बः निकुम्बस्यामिताश्वः ततश्च कृशाश्वः तस्माच्च प्रसेनजित् प्रसेनजितो युवनाश्वो भवत्। तस्य च पुत्रस्याति निर्वेदानमुनीनामाश्रममण्डले निवसतो दयालुभिर्मुनिभिरत्पत्योपादनयिष्टे कृता। तस्यां च मध्यरातो निवृत्तायां मन्त्रपूतजलपूर्णं कलशं वेदि मध्ये निवेश्य ते मुनयः सुषुपुः सुप्तेषु तेषु अतीव तट्त्रिटत् परितस्त भूपालस्तमाश्रमं विवेश। सुप्तांश्च तान् ऋषीन्नेवोत्थापयामास। तच्च कलशमपरिमेयामाहात्म्यं मन्त्रपूतं पपौ। प्रबुद्धाश्च ऋषयः पपृच्छो केनेतन मन्त्रपूतं वारिपीतम् अत्र हि राज्ञो यौवनस्वपत्नी महाबलपराक्रमं पुत्रं जनयिष्यते। इत्याकर्ण्य स राज्ञा अजानता मया पीतमित्याह। गर्भश्च यौवनस्वस्योदरे अभवत् क्रमेण च बभ्रधे। प्राप्तसमयश्च दक्षिणं कुक्षिमवान् निपतिर्निवेद्य निश्चक्राम न चासो राज्याममार। जातो न मे साकं धास्यते ते मुनयः प्रोचुः। अथागत्य देवराजो ब्रवीत् मामयं धास्यते। ततो मां धृतान्नामासो भवत्। वक्त्रे चास्य प्रदेशिनी देवेन्द्रेण निस्त्यातां पपौ तां चामृतस्त्राविणी मा स्वाद्यन्नेव सा व्यवर्धयत्। ततस्तु मन्धाता चक्रवर्ते सत्त्वधीपा महीं बुभुजे। तत्रायं श्लोकः यावत् सूर्य उदेयस्तं तावच्च प्रतिष्ठते सर्वं तद्यौवनस्वस्य मन्धातुं क्षेत्रमुच्यते। मन्धाता शतबिन्दोर्दुहितरं बिन्दुमतेमुपयेमे पुरुकुत्समम्बरेशं मुचुकुन्दं च तस्यां पुत्रत्रयमुत्पादयामास। 50 दुहितरं तस्यामेव तस्य नृपतेर्बभूवुः। तस्मिन्ननन्तरे बृहद्वच सौभरिर्नाम महर्षिरन्तर्जले 12 कालमुवास।
तत्र चान्तर्जले सम्मदो नामाप्ते बहुप्रजो अतिमात्र प्रमाणो मीनाधिपतिरासीत् तस्य च पुत्रपौत्र दौहित्रा पृष्ठतोऽग्रतः पार्श्वयो पक्षपुच्छशिरसां चोपरे भ्रमन्तस्तेनेव सदा हर्निशम्मतिनिर्वृत्ता हरिमिरे सा चापत्यस्पर्शयोपचीय मानप्रहर्ष प्रकर्षो बहुप्रकारं तस्य ऋषे पश्यतस्तेरात्मजा पुत्रं पौत्रदौहित्रादिभिः सहानुदिनं सुतरां रेमे अथान्तर्जालवस्थित सौरभिरेकाग्रगत समाधे मपहायानुदनं तस्य मत्स्यस्यात्मज पुत्रपौत्र दौहित्रादिभिः साहासिरमणीयतामवेक्ष चिन्तयत् अहो धन्योऽयमीदृशम् अनमभिमतं योन्यन् रमवाप्ये विविराज पुत्र पौत्र दौहित्रादिसह रममाणोति वासकं स्पृहामुत्पादयते वयमप्येवं पुत्रादिभिस्तः ललितं रंस्यामहे इत्येव किमिमाकाङ्क्षन् सा तस्मादन्तर्जला निष्क्रम्य सन्तानाय निवेष्टुकामः कन्यार्थं मन्धातारं राजानमगच्छत् आगमनश्रवणसमनन्तरं चोत्थाय तेन राज्ञा सम्यग् गर्घ्यादिना सम्पूजिता कृतासन परिग्रह सौबरिरुवाच राजानं सौबरिरुवाच निवेष्टुकामोऽस्मि नरेन्द्रकन्यां प्रयच्छ मे मा प्रणयं विवाञ्छे नयर्थिनं कार्यवशादुपेता ककुस्थवंशे विमुखा प्रयान्ते अन्येऽपि सन्तेव नृपा पृथिव्यां मन्दातरेषां तनया प्रसूताः किं त्वर्थिनामामर्थदानदीक्षा कृतव्रतं श्लाघ्यमिदं कुलं ते शतार्धसङ्ख्यास्तव सन्ति कन्या तासां ममेकां नृपते प्रयच्छ यत्प्रार्थना भङ्गभयात् बिभेमि तस्मादहं राजवरात् दुःखात् श्रीपराशर उवाच इति ऋषिवचनमाकर्ण्य स राजा जराजर्जरिता देहं ऋषिमालोक्य प्रत्याख्यानकातरस्तस्माच्च शापभीतो बिभ्यत किञ्चित् दधो मुखश्चिरं दध्यो च सौभिरुवाच नरेन्द्र कस्मात् समुपैसि चिन्ता मसय्यमुक्तं न मयात्र किञ्चित् यावश्च देयातनयात एव कृतार्थता नो यदि किं न लब्धा श्रीपराशर उवाच अथ तस्य भगवतः शापभीतः सप्रश्रयस्तमुवाच सा राजा राजोवाच भगवन् अस्मत्कुलस्थितिरियं य एव कन्याभिरुचितोऽभिज्जनवरान् तस्मै कन्यां प्रदीयते भगवद्याञ्चास्मन्मनोरथान् अपि गोचरवर्तिने कथमप्येषा सञ्जाता तदेव उपस्थितेन विद्मा किं कुर्व इत्येतन्मया चिन्त्यत् इत्यभिहिते च तेन भूभुजा मुनिरचिन्तयत् अयमन्यो सम्प्रत्याख्यानोपायो वृद्धोऽयमनविमता स्त्रीणां किमुता कन्यकानां मिथ्यमुनां सञ्चित्येतभिमत मे वस्तु तथा करिष्यामीति सञ्चित्य मन्धातरं उवाच यद्देवं तदादृश्यास्तस्माकं प्रवेशाय कन्यान्तः पुरवर्षर्वरो यदि कन्येवा काञ्चन मामभिलषते तदाहं दारसङ्ग्रहं करिष्यामि अन्यथा चेत् तद्दलमस्माकम् एतेनातीतकालारम्भणे नेत्युक्त्वा विरराम ततश्च मन्धात्रा मुनिशापशङ्कितेन कन्यातः पुरः वर्षवरसमाप्यप्तः तेन सह कन्यान्तः पुरं प्रविवेशन्नेव भगवान् नखिलसिद्धगन्धर्वेभ्योतिशयेन कमनीयं रूपमकरोत् प्रवेश्य च तं ऋषिमन्तः पुरे वर्षवरस्था कन्याः प्राह भवतीनां जनहिता महाराज समाज्ञापयते अयमस्मान् ब्रह्मर्षे कन्यार्थं समवज्ञागतः मया चास्य प्रतिज्ञातं यद्यस्मत्कन्याया काचित् भगवन्तं वरयते तत् कन्यायाश्छन्देनाहं परिपन्थानं करिष्यामीत्याकर्ण्य सर्वा एव ताः कन्या सानुरागाः सप्रमादाः करेणव इवे भयूथपतिं तं ऋषे महमहमिकया वरयां बभूवुर्वोच्चुश्च अलं भगिन्योऽहमिमं वृणोम्यहं नैष तवानुरूपः ममेष भर्ता विधिनैव सृष्टाः स्मस्योपमं प्रयाहे भृतो मयायं प्रथमं मयायं गृहं विशन्नेव विहन्यसे किम् मया मयेतेक्षितिपात्मजानां तदर्थमत्यर्थकलिर्बभूव यदा मुनिस्ताभिरते बर्हद्दात् वृतस्य कन्याभिरनिन्द्यकीर्तिः तदा स कन्याधिकतो नृपाय यथावदाचष्ट विनम्रमूर्तिः श्रीपराशर उवाच तदवगमात् किं किमेतत् कथितम् एतत् किं करोमि किं मया विहितमित्याकुलमतिरन्निच्छन्नपि कथमपि राजानुमेने कृतानुरूप विवाहश्च महर्षे सकला एव ताः कन्या स्व माश्रमं मानयत् तत्र चाशेषशिल्पकल्पप्रणेतारं धातारं विवान्यं विश्वकर्माण्यमाहूय सकलकन्यानाम् एकैकस्य प्रोत्फुल्लपङ्कजा कूजतकलहंसाकारण्डवादे विहङ्गमाभिराम जलाशया सोपधाना सावकासा
साधुसय्या परिच्छदा प्रसादा कियन्ताहमित्यादिदेश तच्च तदेवानुष्ठितमशेष शिल्पविशेषाचार्यत्वष्टादर्शितवान् तथा परमर्षिणा सौवर्ण्याज्ञस्तपस्तेन गृहे स्वनिवार्यतानन्दनाम महानिधिसाराश्चक्रे ततो नवरतेन भक्ष्यभोज्जलेय्याद्युप भोगे रागानुगत भृत्यादिहीन श्मशेषगृहे सताच्छितेश दुहितर भोजयामासुः एकदा तो दुहित्रे स्नेहा कृष्टहृदयस्थ महीपते हृददुःखितास्ता उत सुखिता वा इति विचिन्त्य तस्य महर्षेराश्रम समीपमुपेत्य स्फुरदंशुमाला ललामां स्फटिकमय प्रसादमाला मतिरम्योपवज्जलाशयां ददर्श प्रविश्य चैकं प्रसादमात्मजां परिष्वज्य कृतासन परिग्रह प्रवृद्ध स्नेहयान् अम्बुगर्भनयनो ब्रवीत् अप्यत्र वस्ते भवत्या सुखयुता किंचित् असुखम् अपि ते महर्षि स्नेहावानुता न स्मर्यते स्मद्गृहवासः इत्युक्त्वा तं तनया पितरमाह तातातिरमणीयः प्रसादोत्रातिमनुज्ञामुपमयते कलवाक्याभिहङ्गामाभिरुता प्रोत्फुल्लपद्माकर जलाशया मनोनुकूल भक्ष्यभोज्यानुलेपन वस्त्रभूषणादिभोगो मृदोनि शयनास्नानि सर्वसम्पत्समेतं मे गार्हस्थ्यं तथापि केन वा जन्मभूमिर्न स्मर्यते त्वत्प्रसादादिमं शेषमतिशोभनं किं त्वेकं ममेतद्दुःखकारणं यदस्मद्गृहान् महर्षि रम्यद्भर्ता न निष्क्रामति ममेव केवलमतिप्रीत्या समीपे परिवर्ते नान्यसामस्मद्भगिनीनाम् एवं च मम सोदर्योऽति दुःखिता इत्येवमति दुःखकारणमित्युक्तस्तया द्वितीयं प्रसादमुपेत्य स्वत्तनयां परिस्थज्योपविष्टस्तथैव पृष्टवान् तयापि च सर्वमेतत् प्रासाद्याद्युपभोगं सुखं वृषमाख्यातं ममेव केवलं मतिप्रीत्या पार्श्वपरिवर्तें नान्यासामस्मद्भगिनीं नानमित्येवमादे श्रुत्वा समस्तप्रासादेषु राजा प्रविवेश तनयां तथैवापृच्छत् सर्वाभिश्च ताभिस्तथैवाभिहिता परितोष विस्मय निर्भर विवश हृदयो भगवन्तं सौभरिमेकान्तवास्थितमुपेत्य कृतपूजो ब्रवीत् दृष्टस्ते भगवन् सुमहानेश सिद्धि प्रभावो नैवं विधि मन्यस्य कस्यचिदस्यात्मो विवृहुदेभि विलस्तदमुपलक्षितं यदेतद् भगवतस्तपसः फलमित्यभिपूज्य तं ऋषिं तत्रैव तेन ऋषिवर्येण सह किञ्चित् कालमविवतोपभोगान् बुभुजे स्वपुरं च जगाम कालेन गच्छता तस्थितासु राजतनयासु पुत्रशतं सार्धमभवत् अनुदिनानुरूढस्नेह प्रसरश्च सा तत्रातेव ममता कृष्टहृदयो भवत् अप्येते समुत्पुत्रा कलभीषभाषिणः पदभ्यां गच्छेतो अप्येते यौवनिनो भवेयुः अपि कृतद्दारानेतान् पश्येयमप्येषां पुत्रा भवेयुः अप्येतत्पुत्रान् पुत्रास्तमनिमितान् पश्यतामित्यादि मनोरथानुदिनं कालसम्पत्ति प्रवृद्धानुपक्षेता चिन्तयामास अहो मे मोहस्याति विस्तारः मनोरथानां न समाप्तिरस्ति वर्षायुतेन तथाब्दलक्षे पूर्णेषु मनोरथानां मुत्पातयस्सन्ति पुनर्नवानां पदभ्यां गता यौवननिश्च जाता दारैश्च संयोगमिता प्रसूताः दृष्टा सुतास्तस्य न सत्प्रसूतिं द्रष्टुं पुनर्वाञ्छति मेऽन्तरात्मा द्रक्ष्यामि तेषामिति चेत् प्रसूतिं मनोरथो मे भविता ततोऽन्यः पूर्णेऽपि तत्राप्य परस्य जन्म निर्वार्यते केन मनोरथस्य आमृत्युतो नैव मनोरथानां मन्तोऽस्ति विज्ञातमिदं मयाद्य मनोरथास्तिक्त परस्य चित्तं न जायते वे परमार्थसङ्गे समे समाधिर्जलवासमिश्र मत्स्यस्य संगात् सहसैव नष्टा परिग्रह संगकृतो मयायं परिग्रहोता च ममातिलिप्सा दुःखं यदैवेक शरीर जन्म शतार्ध संख्याकमिदं प्रसूतं परिग्रहेण क्षतिपाप्मजानां सुतैरनेकैर्बहुले कृतं तत् सुतात्मजैस्तत्तनयश्च भूयश्च तेषां च परिग्रहेण विस्तारमे शत्रुदुःखहेतु परिग्रहो वै ममताभिधानः चिरणं तपो यत्तु जलाश्रयेण तस्यर्धरे सा तपसोऽन्तराय मत्स्यस्य संगादभवच्च यो मे सुतादिरागो मुषितोऽस्मि तेन निसङ्गदा मुक्तिपदं यतीनां संगादशेषा प्रभवन्ते दोषाः आरूढयोगो विनिपात्यते धाम संगेन योगे किमुतल्पबुद्धिः अहं चरिष्यामि तदात्मनोऽर्थे परिग्रह ग्राह गृहीत बुद्धिः यदा हि भोग्यपरिहीन दोषो जनस्य दुःखैर्भविता न दुःखे सर्वस्य धातारमचिन्त्य रूप मणोरणीयां समते प्रमाणं सितासितं चेश्वरमेश्वराणाम् आराधयिष्ये तपसैव विष्णुं
तस्मिन्न शेषो जस सर्वरूपे न व्यक्त विस्पृष्ट न वनन्ते ममाचलं चित्तमपेत दोषं सदास्तु विष्णुर्भवाय भूयः समस्त भूतादमलानन्ता सर्वेश्वरादन्यदनादिमध्यात् यस्मान्न किञ्चित्तमहं गुरूणां परं गुरुं संश्रमयेमि विष्णुं श्रीपराशर उवाच इत्यात्मानमात्मनैवाभिधायासौ सौभरिर्पहाय पुत्रगृहासन परिच्छदादिक्कम शेषमर्थजातं सकलभार्या समन्वितो वनं प्रविवेश तत्राप्यनुदिनं वैखानस निष्पाद्यम् अशेषक्रियाकलापं निष्पाद्य क्षपित सकल पापः परिपक्व मनोवृत्ते रात्मन्यग्रीन् समारोप्य भिक्षुरभवत् भगवत्या सज्जाखिलं कर्म कलापं हित्वानन्तमज मनादुनिधनम् अविकार मरणादिद्धर्ममवाप परमनन्त पर्वतामच्युतं पदम् इत्येतन्माधान्तो दुहित्रे सम्बन्धादाख्यातं यश्चेतत् सौभरचरितमनुस्मृति पठति पाठयति शृणोति श्रावयति धरत्यवधारयति लिखति लेखयति शिक्षयत्य अध्यापयत्युपदिशति वा तस्य षड्जन्मानि दुस्तन्तते रसद्धर्मो वाङ्मनसयो रसमार्गाचरणमशेषहेतुषु वा ममत्वं न भवति। श्रीविष्णुपुराणे चतुर्थे अंशे द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः मानधाता की संतति, त्रिशंकु का स्वर्गारोहण तथा सगर की उत्पत्ति और विजय। अतश्च मंधातो पुत्र संततिरभिधीयते अम्बरीशस्य मानधात्रे तनयस्य युवान स्वपुत्रोरभूत् तस्माद्धारेतः यतोऽङ्गिरसो हारेताः रसातले मौनेया नाम गन्धर्वा बभूवुः षट्कोटि संख्याता तैरशेषाणि नागकुलान्यपहृत प्रधान रत्नाधिपत्यान्यक्रियन्त तेश्च गन्धर्ववीर्यावधूतैरस्तिक्स्वरैस्तु यमानो भगवन् शेषदेव स्तव श्रवणोन्मीलितो निपुण्डरेक नयनो जलशयनो निद्रावसानात् प्रबुद्धा प्रणिपत्यापि हता भगवन्नस्माकमेतेभ्यो गन्धर्वेभ्यो भयमुत्पन्नः कथमुपशतमेष्यतीति आह च भगवान् नानादि निधान पुरुषोत्तमो योऽसो यौवनस्वामन्धातुं पुरुकुत्सनामा पुत्रस्तमः मुनुप्रविश्यतान् देशान् दुष्टगन्धर्वानुपशमं नयिष्यामिति तदा कर्ण्य भगवते जलशायिने कृतप्रणामाः पुनर्लागलोकमागताः पन्नगाधिपतयो नर्मदां च पुरुकुस्नानाय चोदयामासुः सा चैनं रसातलं नीतवते रसातलगतश्चासो भगवत्तेजसाप्येतात्मना विव्यः सकल गन्धर्व निजगान् पुनश्च स्वपुरमाजगाम सकल पन्नगाधे पतयश्च नर्मदाये वरं ददुः यस्तेनुस्मरणं समवेतं नाम ग्रहणं करिष्यति न तस्य सर्पविषभयं भविष्यतीति। अत्र च श्लोकः नर्मदाये नमः प्रातर्नर्मदाये नमो निशे नमस्तु नर्मदे तुभ्यं त्राहि मां विषसर्पतः इत्योच्चार्य अहर्निशम् अन्धकार प्रवेशे वा सरतिर्न दश्यते न चापेकतानुस्मरण भुजो विषमपि भुक्तमुपघाताय भवते पुरुकुत्साय सन्तति विच्छेदो न भविष्यतीत्युरगपतयो वरं ददुः पुरुकुत्सो नर्मदायां त्रसदस्युमजीजनत् त्रसदस्युतरसम्भूतो नरण्यः यम रावणो दिग्विजये जगान् अनरण्यस्य प्रसदस्व हर्यस्व पुत्रो अभवत् तस्य च हस्तः पुत्रो अभवत् ततश्च सुमनस्तस्यापि त्रिन्धवा त्रिधन्वनस्त्यास्त्रणेः प्रयारुणे सत्यव्रतः योऽसो त्रिशङ्कु संज्ञामवाप सा चाण्डालतामुपगतश्च 12 वार्षिक्यामनावृष्टा विश्वामित्रकलत्रापत्यशोषणार्थं चाण्डाल प्रतिग्रह परिहराय च जाह्नवेतेरन्यग्रोधे मृगमांसमनुदिनं बबन्ध सा तु परितुष्टेन विश्वामित्रेण सशरीर स्वर्गमारोपितः त्रिशङ्कुर्हरिश्चन्द्र तामस रोहिता स्वततश्च हरितो हरितश्च चञ्चु चञ्चोर्विजय वसुदेवो रुरुको विजयाद्रुरुकस्य वृकः ततो वृकस्य बाहुर्ये स्व हे हयाताल जङ्गादभे पराजितोऽन्यवर्ता महिषासह वनं प्रविवेश तस्याश्च सपत्न्या गर्भस्तम्भानाय गरो दत्तः तेनाश्च गर्भसप्तवर्षाणि जठर एव तस्थौ स च बाहुर्वृद्धा भावाद्वरवाश्रमं समीपे ममार सा तस्य भार्यां चितां कृत्वा तमारोप्यानुमरणकृतनिश्चया भूत् अथेता मतीता नागवर्तमानकालत्रये वेदे भगवानोर्वस्त्राश्रमनिगर्वब्रवीत् अमलमलमनेना सद्ग्रहेणाखिल भूमण्डलपते रतिवीर्यपराक्रमो नैकयज्ञकृदरापते पक्षकर्ता तवोदरे चक्रवर्ते तिष्ठते नेवमते साहाय्य साध्यवासने
भवते भववित्युक्ता सा तस्मादनुमरण निर्बन्धाद्विरमाम तेनेव च भगवता स्वस्राश्रममान्येता तत्र कतिपय दिनाभ्यन्तरे च सहैव तेन गरेण अतितेजस्वी बालको जज्ञे तस्योर्वो जातकर्मादिक्रिया निष्पाद्य स्थगर इति नाम चकार कृतोपनयनं चैनमोर्वो वेदशास्त्राण्यस्त्रं चाग्नेयं भार्गवाख्यमध्यापयामास उत्पन्न बुद्धिश्च मातरमब्रवीत् अम्ब कथमत्र वयं क्व वा तातोऽस्माकमित्येव मादिपृच्छन्तं माता सर्वमेवावोच्यते ततश्च पितृराज्यापहरणादमर्षितो हे हयालात जंगादि विधाय प्रतिज्ञामकरोत् प्रायशश्च हे हयालङ्गजङ्गान् शकयवन काम्बोज पारद प्लवा हन्यमानास्तत्कुलु गुरुं वसिष्ठं शरणं जगमुः अथैनान् वसिष्ठो जीवन मातृकान् कृत्वा सगरमाह वत्सालमेभिर्जीवन मृते करेरनुस्ते एति च मयेव तत्प्रतिज्ञा परिपालनाय निज धर्मा द्विज संग परित्यागं कारिता तथेति तद्गुरुवचनम् अभिनन्द्यं तेषां वेषान्यत्वमकारयत् यवान् मुनिदाशिरसो ऊर्ध्वमुण्डिता तच्छक्रान् प्रलम्बकेशान् पारदान् पल्लवान् श्मश्रोद्धारान् निस्वाध्यान् वशक्करान् एतानन्याश्च क्षत्रियांश्चकार एते चात्मधर्म परित्याग ब्रह्मणे परित्यक्ता म्लिच्छतां ययुः सगरोपे स्वधर्मिष्ठानम् अगम्यता स्खलित चक्र सप्तद्वीपवते मिमामुर्वे प्रशसास एते विष्णुपुराणे चतुर्थे अंशे तृतीयोऽध्यायः अथ चतुर्थोऽध्यायः सगर सौदास खटवांग और भगवान राम के चरित्र का वर्णन। श्री पराशर उवाच काश्यपदुहिता सुमतिर्विदर्भ राजतनया केशिनो च द्वे भार्ये सगरस्यास्त्याम् ताभ्यां चापत्यार्थमोर्वं परमेण समाधिर्नाराधितो वरमादात् एका वंशकरमेकं पुत्रमपरा षष्ठीं पुत्रसहस्राणां जनहिष्यतीति यस्या यदभिमतं तदिच्छया गृह्यतामित्युक्ते केशिन्येकं वरयामास सुमते पुत्रसहस्राणि षष्ठीं बभ्रे तथेत्युक्ते अल्पे रहोबे केशिनी पुत्रमेकमसञ्जन सनामानं वंशकरमसूतं काश्यपतनया यास्तु सुमत्या षष्ठे पुत्रसहस्राण्यभवन् तस्मद्दशमङ्गन्दान्दंशुमान् नाम कुमारो जज्ञे स त्वमसंज्ञजो बालो बाल्यदेवा सद्वृत्तो अभूत् पिता च चिन्तयत् अतितमतीत बाल्यसबुद्धिमान् भविष्यतीति अथ तत्रापि च वयस्यातीते असच्चरितमेनं पिता तत्याज तान्यपि षष्ठे पुत्रसहस्राण्यं समञ्चन सचरितमेवानुचक्रुः ततश्च समञ्जसचरितानुकारिभिः सागरैरप्त्वस्तयज्ञादिसन्मार्गे जगद्देवा सकलविद्या मयमसम्पृष्टमशेषदोषैर्भगवतः पुरुषोत्तमस्यान्सर्भूतं कपिलं प्रणम्य तदर्थमुचुः भगवन्नेभिः सगरत नगेरसमञ्जनसचरितमनुगम्यते कथमेभिरसद्वृत्तमनुरसद्भिर्जगत् भविष्यतीति अत्यार्थ जगत्परिणात्राणाय च भगवतोऽत्र शरीरग्रहणमित्याकरण्य भगवानां ह्यल्पमेव दिनर्विनक्ष्यतीति अत्रान्तरे च सगरो हयमेधमारभत तस्य च पुत्रैरधिष्ठित मत्स्याश्वमकोपहृत्य भुवो बिलं प्रविवेश ततस्तनयाश्चाश्वक्षुरगतिः निर्बन्धेनावमेके कतो भोजनं चस्रु पाताले चाश्वं परिभ्रमन्तं तमवनिपते तनयास्ते ददृशो नातिदूरे वस्थितं च भगवन्तमपघने शरत्कालेर्कमिव तेजोभिर्नव ऊर्ध्वं मदश्चाशेषदिशश्चोद्भासयमानं हयहर्तारं कपिलर्षिमपश्यन् ततश्चोद्यतायुधा दुरात्मानो यमस्मत्पारे यज्ञविघ्नकारे हन्यन्तां हयकर्ता हन्यतामित्यवोच्च नभ्यधावश्च ततस्तेनापि भगवता किञ्चित् देशत् परिवर्तित लोचनेनावलोकितस्ताव शरीरसमुत्थेनाग्निनादयमाना विनेशुः सगरोप्य अवगम्य अश्वानुसारि तत्र पतबलमशेषं परमर्षिणा कपिलेन तेजसा दग्धं ततोऽंशुमन्तः मसमञ्जसपुत्रं वश्वाननाय युयोज स तु सगरतनया खातमार्गेण कपिलमुपगम्य भक्तिनम्रस्तदा तुष्टाव अथेनं भगवन्नाह गच्छेनं पितामहायास्त्वं प्रापय वरं वृणीस्व च पुत्रकपौत्रः कश्च ते स्वर्गादङ्गां भुवमानिष्यत इति अथांशुमानपि स्वर्यातानां ब्रह्मदण्डहतानां मस्पृह पितॄणां स्वर्गयोग्यानां स्वर्गप्राप्तिकरं वरमस्माकं प्रयच्छेति प्रत्याह तदा कर्ण्यतं च भगवान्नाह उक्तमेवे तन्मयाद्या पौत्रस्ते त्रिवाङ्गदा भुवमानिष्यतेति तदम्बसा च श्रीस्पृष्टे स्वं भस्मसूते एते च स्वर्गमारोक्षन्ति भगवद्विष्णुपादाङ्गुष्ठनिर्गतस्य हि जलस्येतनमाहात्म्यं यन्न केवलमभिसन्धिपूर्वकं स्नानद्युपभोगोषु
उपकारक मनीषिभिः संहितमप्यपरेत प्राणस्यादिस्ति चर्मस्नायुकेशाद्युपस्पृष्टं शरीरजमपि पद्मं सद्य शरीरिणं स्वर्गं नयतीत्युक्तः प्रणम्य भगवते श्वमादाय पिता महयज्ञं मा जगाम सगरोप्यश्वमासाद्यतं यज्ञं समापयामास सगरं चात्मजप्रीत्या पुत्रत्वे कल्पितवान् तस्यांशुमतो दिलीपः पुत्रोऽभवत् दिलीपस्य भगीरथः योऽसौ गङ्गास्वर्गादिहानीय भागीरथी संज्ञा चकार भगीरथः सुत्रोत्राच्छ्रुतः तस्यापि नाभागः ततोऽम्बरीशः तत्पुत्र सिन्धुद्वीपः सिन्धुद्वीपाद् युतायुः तत्पुत्रश्च ऋतुपर्णः योऽसो नलसहायो अक्षयः हृदयो भूत् ऋतुपर्णपुत्र सर्वकामः तत्तनयः सुदासः सुदासात् सौदासौ मित्रसः नामा सचाटव्यां मृगयार्थे पर्यटन व्याघ्रद्वयमपश्यत् ताभ्यां तद्वनमपमृगं कृतं मत्वेकं तयोर्बाणेन जगान प्रियमाणश्चासावते भीषणा कृते रतिकरालवदनो रक्षसो भूत् द्वितीयोऽपि प्रतिक्रियां ते करिष्यामित्युक्त्वान्तर्दधानं जगाम कालेन गच्छता सौदासो यज्ञमयजत् परिनिष्ठित यज्ञे आचार्ये वसिष्ठे निष्क्रान्ते तद्रक्षो वसिष्ठरूपमास्थाय यज्ञावसाने मम नरमांस भोजनं देयमिति तत्संक्रियतां क्षणादागमिष्यामि तत्युक्त्वा निष्क्रान्तः भूयश्च सुदवेशं कृत्वा राजाज्ञया मानुषं मासं संस्कृत्य राज्ञे निवेदयत् असावपि हिरण्यपात्रे मांसमादाय वसिष्ठागमन प्रतीक्षा को भवत् आगताय वसिष्ठाय निवेदितवान् स चाप्य चिन्तय हृदौ अस्य राज्ञो दौशील्यं येतेन मासं सस्माकं प्रयच्छति किमेतद्द्रव्यजातमिति ध्यानपरो अभवत् अपश्यच्च तन्मासं मानुषम् अतः क्रोधत् कलुषे कृतचेता राजने शापमुत्ससर्जा यस्मादभुज्यमेतत् तस्माद् विधानं तपस्विनामवगच्छन्नपि भवान् मह्यं ददाति तस्मात् तवैवात्र लोलुपता भविष्यतीति अनन्तरं च तेनापि भगवते वाभिहिते स्मित्युक्ते किं किं मया विहितमपि ते मुनिः पुनरपि समाधौ तस्थौ समाधि विज्ञानावर्ताच्चानुग्रहं तस्मै चकार नात्यान्तिकमेतद् 12 शब्दं तं भोजनं भविष्यतीति असावपि प्रति गृह्योदकाञ्जलि मुनिशाप प्रदानयोद्यतौ भगवन्नयस्मद्दुर्न्यहस्तेन कुलदेवता भूतमाचार्यं सप्तमिति मदन्त्या स्वपत्न्या प्रसादितसय्याम् अम्बुदरक्षणार्थं तप्छाम्बपाम्बु नोर्व्यां च चाकाशे चिक्षेप किं तु तैनैव स्वपदौ चिषेत् स तेन क्रोधाश्रितेनाम्बुना दग्धच्छायो तत्पादौ कल्मासनामुपगतौ ततः स कल्मासपादसंज्ञामवाप वसिष्ठस्तापा च षष्ठे काले राक्षसस्वभाव मेत्याटव्यां पर्यटन्नेकशो मानुषान् भक्षयत् एकदा तु कञ्चन मुनिमृतुकाले भार्या सङ्गतं ददर्श तयोश्च तमतिभीषणं राक्षसस्वरूपमवलोक्य त्रासा दम्पत्यो प्रधावित्ययो ब्राह्मणं जग्राह ततः सा ब्राह्मणी बहुशतमपि यायवते चितवते प्रसीद्वेक्षाको कुलतिलकभूतं महाराजो मित्रसहो न राक्षसः नरहसे स्त्रीधर्मसुखाभिज्ञो मया कृतार्थः यस्माद्भर्तारं हन्तुमित्येवं बहुप्रकारं तस्या विलपन्त्या व्याघ्रः पशुमिवारण्यभिमतं तं ब्राह्मणम् अवक्षयत् ततश्चाति कोपसमन्विता ब्रह्मणि तं राजानं शशाप यस्माद्देवं मय्य तृप्तायां तयायं मत्पतिर्भक्षिता तस्मात् त्वमपि कामोपभोग प्रवृत्तो अन्तः प्राप्स्यते शप्त्वा चैवं साग्निं प्रविवेश ततस्तस्य 12 पर्यये विमुक्तशापस्य स्त्रीविषयाभिलाषणो मदयन्ती तं स्मरयामास तथा परमसौ स्त्रीभोगं तत्याज वसिष्ठश्च पुत्रेण राज्ञा पुत्रार्थमभ्यर्थितो मदन्त्या गर्भाधानं चकार यदा च 7 वर्षाण्यसौ गर्भो न जज्ञे ततस्तं गर्भश्मना सा देवी जघान् पुत्रश्चाजाय तस्य चाश्म इत्येव नामाभवत् अश्मकस्य मूलको नाम पुत्रो भवत् योऽसो निक्षत्रेक्ष्मातलेऽस्मिन् क्रियमाणे स्त्रीभिर्विवस्त्राभे परिवारार्थं रक्षितस्ततं नारी कवचमुदाहरन्ति मूलका दशरथस्तस्मादे लिविलतश्च विश्वसः तस्माच्च खट्वाङ्गो योऽसो देवासुरसङ्ग्रामे दैवैरभ्यर्थितो सुराञ्जघान् स्वर्गे च तत्प्रियैर्देवे वरग्रहणाय चोदितः यद्यपश्यम्बरो ग्राह्य तन्मायोः कथ्यतामिति अनन्तरं च तैरुक्तम् एकमुहूर्तप्रमाणं तवायुरक्योत्स्थाखलितं गतिना विमानेन लघिमगुणो मर्त्यलोकमागम्ये ददमाह
यथा न ब्राह्मणेभ्यस्तकासाद्यात् आत्मापि मे प्रियतरो न च स्वधर्मोल्लङ्घनं मया वृक्षादिकेष्वत्तव्यतिके सति दृष्टिर्ममाभूत् तथा तमेव मनुजमानुस्मृतं भगवन्तं स्खलितगतिः प्रापयेयमित्यशेषदेव गुरो भगवत्या निर्देश्य वपुषि सत्तात्मसत्रात्मात्मानं परमात्मनि वासुदेवाख्ये योजितत्रैव च लयमवाप अत्रापि श्रूयते श्लोको गीतः सप्तर्षिभिः पुरा खट्वाङ्गेन समोऽन्यान्यः कश्चिदुर्व्यां भविष्यति येन स्वर्गादिह गम्या मुहूर्तं प्राप्य जीवितं त्रयोभिः संहिता लोका बुद्ध्या सत्येन चैव हि खट्वाङ्ग दीर्घबाहु पुत्रो अभवत् ततो रघुरभवत् तस्मादप्यजः अजात् दशरथः तस्यापि भगवान् अब्जनाभो जगतः स्थित्यर्थमात्मांशेन राम लक्ष्मण भरत शत्रुघ्न रूपेण चतुर्धा पुत्रत्वमायासीत् रामोऽपि बालः एव विश्वामित्रयागरक्षणाय गच्छंस्ताटाकां जगान् यज्ञे च मारे च मिषु वातातहं समुद्रे चिक्षेप सुबाहु प्रमुखाश्च क्षयमनयत् दर्शनमात्रे नाहल्यामपापां चकार जनकगृहे च माहेश्वरं चापमानाय सेन बभञ्ज सीतामयो निजां जनकराजतनयां विद्यशुक्लां लेभे सकलक्षत्रियच्छय कारणमशेष हयकुल धूमकेतुभूतं च परशुरामस्तापसतवेत्य बलावलेपं चकार पितृवचनाच्चागणित राज्याभिलाषो भ्रातृभार्या समेतो वनं प्रविवेश विराधखरदूषणादिनकबन्धवालिनो च निजगान् बद्ध्वा चाम्बो निधिमशेष राक्षसकुलक्षयं कृत्वा दशानपाहृतं भार्यां तदवदापहृतं कलङ्कामय्यपनलप्रवेश शुद्धामशेषदेव सङ्गे स्तूयमानशीलानां जनकराजकन्यायमयोद्धात्मान्निन्ने ततश्चाभिषेकमङ्गलं मैत्रेय्य वर्षशतेनापि वक्तुं न शक्यते संक्षेपेण श्रूयताम् लक्ष्मण भरत शरक्तुघ्न विभीषण सुग्रीवाङ्गद जाम्बवद्ध हनुमत् प्रभृतेभ्यः समुत्फुल्लवदने छत्र चामरादियुते सेव्यमानो दाशरथिर्ब्रह्मदैताग्ने यमनिरतिवर्ण वायुकुबेरेशान प्रभृतिभिः सर्वामरेर्वसिष्ठ वाल्मदेव वाल्मीकि मार्कण्डेय विश्वामित्र भरद्वाज अगस्त्य प्रभृतिर्मुनिवरैः ऋग्यजुषामाथर्वभिः संस्तूयमाने नृत्यगीतवाद्याखिल लोकमङ्गलवाद्ये वीणा वेणुमृदङ्गभेरी पट्टः शङ्खकलाहलो मुखप्रभृतेभिर्नादुरे देव समस्त भूभृतां मध्ये सकल लोकरक्षणार्थं यथोचितमपेक्षितो दाशरथी कौसलेन्द्रो रघुकुलतिलको जानकी प्रियो भ्रातृत्रय प्रिय सिंहासनगता एकादशाब्द सहस्रम राज्यमकरोत् भरतोऽपि गन्धर्व विषया साधनाय गच्छन् संग्रामे गन्धर्व कोटिस्तिस्रो जगान् शत्रुघ्नेनाप्यमितबल पराक्रमो मधुपुत्रो लवणो नाम राक्षसो निहतो मथुरा च निवेशिता इत्येवमाद्यति बल पराक्रम विक्रमैर्दृष्ट संहारिणो शेषस्य जगतो निष्पादित स्थितयो राम लक्ष्मण भरत शत्रुघ्ना पुनरपि दिवमारूढाः ये पितेषु भगवन् दश्वेश्वरागिण कोसलनगर जानापदास्ते पितन् मंगल तत्सालोक्यतमावतु अधिदुष्ट संहारिणो रामस्य कुशलवो द्वौ पुत्रौ लक्ष्मणस्य अंगद चक्रकेतुः तत्पुष्कलो भरतस्य सुबाहु शूरसेनो शत्रुघ्नस्य कुशस्यापि रतिथेरपि निषदः पुत्रो अभूत् निषदस्याप्य नलस्तस्मादपि नभा नभसः पुण्डरीकस्तत्तनयः क्षेमधन्वा तस्य च देवानीक तस्यापि हीनको हीनकस्यापि रुरुतस्य च पारयात्रक्का देवलो देवलाद्वचलः तस्याप्युक्तः उत्काचः व्रजनाभ्यस्तस्माच्छङ्खण तस्माद्युतिशाश्वतस्तश्च विश्वसहो जज्ञे तस्माद्हिरण्यनाभो यो महायोगेश्वराज्ये मे निशय्याद्य वल्गाद्योगमवाप हिरण्यनाभस्य पुत्रः पुष्य तस्माद् ध्रुव सन्दितदर्शनस्तस्माद् अग्निवर्णस्ततः शीघ्रगत तस्मादपि मरुः पुत्रो अभवत् योऽसो योगमास्थायाद्यापि कलापग्राममाश्रित्य तिष्ठति आगामयुगे सूर्यवंशः छत्र प्रवर्तयिता भविष्यति तस्यात्मजा प्रसुप्तस्तस्यापि सुसुन्दे ततश्चाप्यमर्षतस्य च सहस्वान्ततश्च विश्वभवः तस्य बृहद्बलः योऽर्जुनतनयेनाभिमन्युना भारतयुद्धे क्षयमनीयत इते इक्ष्वाकुभूपाला प्रधान्येन मयेरिताः एतेषां चरितं शृण्वन् सर्वपापैः प्रमुच्यते इति श्रीविष्णुपुराणे चतुर्थे अंशे चतुर्थोऽध्यायः। अथ पंचमोऽध्यायः निमिचरित्र और निमिवंश का वर्णन। श्री पराशर उवाच इक्ष्वाकुतनयो योऽसो निमिर्नाम सहस्रं वत्सरं सत्रमारेभे
वसिष्ठं च होतारं वारयामास तामाह वसिष्ठो हमिन्द्रेण पञ्चवर्ष शतयागार्थं प्रथमं वृतः तदनन्तरं प्रतिपाल्यता मागतस्त्वावपैरिग्भिर्भविष्यामित्युक्ते स पृथ्वीपतिर्न किञ्चिदुक्तवान् वसिष्ठोऽप्यनेन समवेन विप्समित्यपरपते यागमकरोत् सोऽपि तत्काल एवान्यर्गौतमादिभिर्यागमकरोत् समाप्ते चामरपतिर्यागे तरया वसिष्ठो निमियज्ञं करिष्यामीत्याजगाम तत्कर्म कर्तृत्वं च गौतमस्य दृष्ट्वा स्वपते तस्मै राज्ञे मां प्रत्याख्याय तद्देन गौतमाय कर्मान्तरं समर्पितं यत्तस्मादयं विदेहो भविष्यतीति शापं ददौ प्रबुद्धश्चासाववने पतिरपि प्राह यस्मान् मां समाभाष्य ज्ञानत एव शयानस्य शापोत्सर्गस्मौ दुष्टगुरुश्चकार तस्मात् तस्यापि देहः पतिष्यतीति शापं दत्त्वा देहमत्यजत तच्छापाच्च मित्रावर्णयोस्तेजसे वसिष्ठश्च चेतः प्रविष्टम् उर्वशी दर्शनाद्भूतबीज प्रपातयोस्तयो सत्याकाशाद्वसिष्ठो देहमपरं लेभे निमेरपि तच्छरीरमिति मनोहर गन्धतैलादिभिरूपसंस्क्रियमाण नैव क्लेशादिकं दोषमवाप सद्यो मृत इवोतस्थौ यज्ञसमाप्तो भागग्रहणाय देवानागतधृत्विज उचुर्यजमानाय वरो दीयतामिति देवश्च छन्दितोऽसो निमिराः भगवन्तोऽखिल संसार दुःखान्तहारः न ह्येताग्द्रिगन्त दुःखमस्ति यच्छरीरात्मयोर्विघ्नो गो भवति तदहमिच्छामि सकललोकलोचनेषु वस्तुं न पुनः शरीरग्रहणं कर्तुमित्येव मुक्तिर्देवैरसावशेषः भूतानां नेत्रेष्ववतारितः ततो भूत्यानुन्वेषमिनेशं चक्रुः अपुत्रस्य च भूभुजः शरीरमराजकरभीरवो मुनयोरण्यामनमथुः तत्र च कुमारो जज्ञे जनजनानका संज्ञां चावाप अभूदद्विदेहोत्स्यपितेति वैदेह मन्मथान् मिथिरति तस्योदावसुः पुत्रो अभवत् उदावसो नन्दिर्वर्धस्ततस्तु केतुः तस्मात् देवराततश्च बृहद्दुःखः तस्य च महावीर्यस्तस्यापि सुधृतिः ततश्च धृष्टिकेतुरजायत धृष्टिकेतुर्हर्यश्व तस्य च मनुर्मनो प्रतीकः तस्मात् कृतरथस्तस्य देवमीढः तस्य च विबुधो विबुधस्य महाधृते ततश्च कतरातः ततो महारोमा तस्य सुवर्णरोमा तत्पुत्रो ह्रस्वरोमा ह्रस्वरोम्णस्तीरध्वजो अभवत् तस्य पुत्रार्थं यजनभुवं कृशतः सीरे सीता दुहिता समुत्पन्ना सीरध्वजस्य भ्राता संकाशदपतेः कुशध्वजान्मासीत् सीरध्वजस्यापत्यं भानुमान् भानुमतशतद्युम्नः तस्य च शुचिः तस्माच्चोर्जनाम पुत्रो जज्ञे तस्यापि शतध्वजः ततः कृते कृतेरञ्जनः तत्पुत्रः कुरुजित् ततो वृष्टिनेमिः तस्मात् श्रुताय श्रुतायुषः सुपार्श्वः तस्मात् सृजयः तथा क्षेमावे क्षेमाविनो नेनः तस्मात् भौमरथः तस्य सत्यरथः तस्मादुपगो उपगोरुपगुप्तः तत्पुत्रः स्वागतस्तस्य च स्वानन्दः तस्माच्च सुवर्चाः तस्य च सुपार्श्वः तस्यापि सुभाषः तस्य सुश्रुतः तस्मात् सुश्रुताज्जयः तस्य पुत्रो विजयो विजयस्य ऋतः ऋतात् सुनयः सुनयात् वीतहव्यः तस्मात् धृतिर्धृतिर्बहुलाश्व तस्य पुत्र कृतिः कृतो सन्तिष्ठेतेयं जनकवंशः इत्येते मैथिलाः प्रायेणेते आत्मविद्याश्रयिणो भूपालाः भवन्ति इति श्रीविष्णुपुराणे चतुर्थे अंशे पंचमोऽध्यायः। अथ षष्ठोऽध्यायः। सोमवंश का वर्णन, चंद्रमा, बुद्ध और पुरुरवा का चरित्र। श्री मैत्रेय उवाच सूर्यस्य वंशा भगवन् कथदा भवता मम सोमस्याप्यखिला वंशान् श्रोतुमिच्छामि पार्थिवान् कीर्त्यते स्थिरकीर्तीनां येषामाद्यापि सन्ततिः प्रसादसुमुखस्तन्तान् ब्रह्मन्नाख्यातुमर्हसि। श्रीपराशर उवाच श्रूयता मुनिशार्दूलं वंशप्रथिततेजसः सोमस्यानुक्रमात् साख्यां यत्रोर्वीर्तपयो भवन् अयं हि वंशोऽतिबलपराक्रमद्युतिशीलचेष्टावद्वीरति गुणान्वितैर्नौसयाति कार्त्यवीर्यार्जुनादिभिर्भूमिपालै अलङ्कृतस्तमहं कथयामि श्रूयताम्। अखिल जगत्सृष्टुर्भगवतो नारायणस्य नाभिसरोजसमुद्भवात् अब्जयोनैर्ब्रह्मणा पुत्रोत्री अत्रे सोमः तं च भगवानाब्जः योनिः अशेषौषधे द्विजनक्षत्राणामाधिपत्येभ्यसेचयत् स च राजसूयमकरोत् तत्प्रभावादत्युत्कृष्टादि
पति अधिष्ठाता तेन मद आविवेश मदावले पाच सकल देव गुरो बृहस्पतिस्तारा नाम पत्नीं जहार बहुशश्च बृहस्पति चोदितेन भगवता ब्रह्मणा चोद्यमान सकलश्च देवर्षिभिर्याच्यमानोऽपि चामुमोच्च तस्य चन्द्रस्य च बृहस्पतिर्द्वेषादुषिणा पार्ष्णिग्राहो भूत् अंगिरसश्च सकाशाद् उपलब्ध्यो भगवान् रुद्रो बृहस्पते साहाय्यम् अकरोत् यतश्चोषणा ततो जम्बकुम्भाद्या समस्ता एव दैत्यदानवानिकाया महन्तम् उद्यमं चक्रुः बृहस्पतेरपि सकलदैवसंनियुतः सहाया शक्नो भवत् एवं च तयोरतिवोग्रसङ्ग्रामस्तारानिमित्तस्तारकामयो नामाभूत् ततश्च समस्तशास्त्रज्ञसुरेषु रुद्रपुरोगमा देवता देवेषु च शेषदानवमुचुः एवं देवासुरावः संक्षोभक्षुब्धहृदयमशेषमेव जगद्ब्रह्माण्डं शरणं जगाम ततश्च भगवानब्जयो निहिरप्यशुनशं शङ्करमसुरादेवांश्च निवार्य बृहस्पते तारामुपदायत् तां चान्तप्रसवामवलोक्य बृहस्पतिरप्याह नैष मम क्षेत्रे भवत्यान्त्यस्य सुतो धार्य समुत्सृजेन मलमलमातिधृष्टान्येते सा चातेनैव मुक्ताति पतिव्रता भर्तृवचनानन्तरं तमिषेकास्तम्भे गर्भमुत्ससर्ज सा चोत्कृष्टमात्र एवादि तेजसा देवानां तेजांस्यां स्याति चारुतया साभिलाषादो दृष्ट्वा देवा समुत्पन्नं सन्देहस्तारां पप्रच्छुः सत्यं कथयास्मात् किमिति सुभगे सोमस्याथवा बृहस्पतेरयं पुत्र इति एवं तैरुक्ता सा तारा ह्रिया किञ्चिन्नोवाच बहुशोऽप्यभिहिता यदा सो देवेभ्यो नाचचक्षे ततः सा कुमारस्ततां शप्तुमद्यत प्राह दुष्टिं कस्मान् मम तातमनाख्यासि अद्यैव ते व्यलीकलज्जावत्यस्था शास्तिमहं करोमि यथा च नैव मद्याप्यति मनमथ रचना भविष्यतीति अथ भगवान् पितामह तं कुमारं सन्निवार्य स्वयमपृच्छितां तारां कथय वत्से कस्यास्मात्मजः सोमस्य वा बृहस्पतिर्वा इत्युक्त्वा लज्जमानामः सोमस्येति ततः प्रस्फुर दुच्छ्वसिता मकलोपाल भगवत्तड उडुनपि कुमारमालिङ्ग्य साधु साधु वत्स प्राज्ञोऽसीति बुध इत्यस्य च नाम चक्रे तदाख्यातमेव तदा सा च यथेलायात्मात्मजगं पुरुर्वत्समुत्पादयामास पुरुर्वत्स्वादिते दानशीलोति यथा त्वेदस्त्वेयं सत्यवादिनां मित्रोपवन्तं मनश्विनं मित्रावरुणशापान् मानुषे लोके मया वस्तव्यमिति कृतमतिरुर्वशी ददर्श दृष्टमात्रे च तस्मिन्नपहाय मानमशेषमापास्य स्वर्गसुखाभिलास्यं तन्मनस्का भूत्वा तमेवोपतस्थे सोऽपि चातामतिशयित सकललोकस्त्रीकान्तिसौकुमार्यलावण्यकतिविलास हासादिगुणामवलोक्य तदा यतत् चित्तवृत्ति बभूव उभयमपि तन्मनस्का मन्यनदृष्टे परित्यक्त समस्तान्यप्रयोजनमभूत् राजा तु प्रागल्भात्तामाह शुभ्रो त्वामह अभिकामोऽस्मि प्रसीदानुरागत् मुदवहेत्युक्ता लज्जावखण्डितमुर्वशी तं प्राह भवत्वेवं यदि मे समय परिपालनं भवान् करोतीत्याख्याहे पुनरपेतामाह आख्याहि मे समयमिति अथ पृष्टा पुनरप्यब्रवीत् शयनसमीपे ममोपकरणत्वयं पुत्रभूतं नापनेयं भवाश्च मया न नग्नो द्रष्टव्याम् घृतमात्रं च ममाहार इति एवमेवेति भूपतेरप्याह तया सह चाव्यप्यतेरकलकायाच्च दृधातिभ्नुनेष्मलपण्डुपखण्डेषु मानसाधिसरस्वती रमणीयेषु रममाण षष्टिवर्षसहस्राण्यदिनं प्रवर्धमान प्रमोदोन्ययत् उर्वशी च तदुपभोगात्मदिनं प्रवर्धमानानुरागा अमरलोकवासेऽपि सा स्पृहां चकार विना चोर्वस्यासुरलोकोप्सरसां सिद्धगन्धर्वाणां च नातिरमणीयो अभवत् ततश्चोर्वशी पुरुरवसोम समयविद्वित्स्वावसुरगन्धर्वसमवेतो निशीशयनाभ्यासादेकमुर्गणं जहार तस्याकाशे नीयमानस्योर्वशी शब्दम् अशृणोत् एवम् उवाच च ममानाथायाः पुत्राः केनापह्रियतेकं शरणमुपयामीति तदा कर्ण्यराजा मानग्नं देवि वक्ष्यतीति न ययो अथान्यमप्युर्णकं मादाय गन्धर्वाययो तस्याप्यह्रियत माणस्याकर्णशब्दमाकाशे पुनरप्यनाथ रहस्य भर्तृका का पुरुषस्त्रेत्या वारणी बभूव राज्याप्यमर्षवशादन्धकारमेतदिति खड्गमादाय दुष्ट हतोऽस्ति
व्याहरन्नभ्यधावत् तावच्च गन्धर्वैरपिते उज्ज्वला विद्युज्जनिता तत्प्रभयाचुर्वशी राजानमुपगताम्बारम् दृष्टापवृतसमया तत्क्षणा देवापक्रान्ता परित्यज्य तावप्युत्कर्णौ गन्धर्वासुरलोकमुपगता राजापि च तौमेषावादाय हृष्टमना स्वशयनमायानो नोर्वशीं ददर्श तां व्यापश्यन् व्यपगताम्बर एवोन्मत्तो बभ्राम कुरुक्षेत्रे तां भोजरसन्याभे सहस्रभिर्सप्सरोभिः समवेतामुर्वशीं ददर्श ततश्चोन्मत्तरूपो जायेह तिष्ठमनसि घोरे तिष्ठवचसि कपटिके तिष्ठित्येवमनेकप्रकारं सूक्तम् अवोचत् आहचोर्वशी महाराजालमनेनाविवेकचेष्टितेन अन्तर्वत्य महमब्दान्ते भवतान्तर्गतव्यम् कुमारस्ते भविष्यति एकां च निशामहं त्वया सह वत्स्यामित्युक्ता प्रहृष्टस्वपुरं जगाम तासां चाप्सरसामुर्वशे कथयामास अयं च पुरुषोत्कृष्टो येनाहमेतावन्तं कालमनुरागाकृष्ट मनसा सहोष्यते एवमुक्तास्ताश्चाप्सरसा ओचुः साधु साध्वस्य रूपमप्यत्यनेन सहस्माकमपि सर्वकालमास्याः भवेदिति अब्देजपूर्णे च राजा तत्र जगाम कुमारं चायुष्मस्ते चोर्वशो ददौ दत्त्वा चैकां निशां तेन राज्ञा सहोषित्वा पुत्रपुत्रोत्पत्तये गर्भमवाप उवाचैनं राजानमस्मत्प्रीत्या महाराजाय सर्व एव गन्धर्वा वरादा संवृता प्रियन्त्यां च वर इति आह च राजा विजितसकलाराते रविहतेन्द्रियसामर्थ्यो बन्धुमानमितबलकोशोऽस्मि नान्यदस्माकमुर्वशी सालोक्या प्राप्तव्यक्तिमस्ति तदहमनया सहोवस्या कालनेतुमभिलषातमित्युक्ते गन्धर्वा राज्ञेऽग्निस्थालिं ददुः ऊचुश्चैनं वग्निमाम्नायुसारिं भूत्वा तथा कृत्वोर्वशी लोकतामनोरथमुद्देश्य सम्यग्यथेत्या तौ वश्यमविलसित मवप्स्यासीत्युक्ततामग्निं स्थालिमादाय जगाम अन्तरट्टव्यामचिन्तयत् अहो मेतीव मूढता किमहमकरवं वन्यस्थालीमयेषा नीता नोर्वशीति अथेनामटव्यामेवाग्निस्थालीं तत्याज सत्पुरं च जगाम व्यतीते अर्धरात्रे विनिद्रश्च चिन्तयत् ममोर्वशी सालोक्या प्राप्त्यर्थमग्निस्थालीं गन्धर्वे दत्ता सा च मया टव्यां परितत्या तदहं तत्र तदाहरणाय यास्यामित्युत्थाय तत्रापि उपगतौ न अग्निस्थालीमपश्यत् शमे गर्भं चाश्वत्थमग्निस्थालिस्थाने दृष्ट्वा चिन्तयत् मयात्राग्निस्थाले निक्षिप्ता सा चाश्वत्थ शमे गर्भो अभूत् तदेनेमावाहमग्निरूपमादाय स्वपुरमभिगम्यारणिं कृत्वा तदुत्पन्नाग्निरूपास्तिं करिष्यामीति एवमेव स्वपुरमभिगम्यारणिं चकार तत्प्रमाणं चाङ्गुले कुर्वन् गायत्रीमपठत् पठतश्चाक्षरसङ्ख्यान्ये वाङ्गुल्यान्यरणभवत् तत्राग्निर्निर्मथ्याग्नि त्रयमाग्नायमानुसारीं भूत्वा जुहाव उर्वशी सालोक्या फलमभिसंहितवान् तेनैव चाग्निविधिना बहुविधान् यज्ञान् निष्ट्वा गान्धर्वलोकान्नवाप्योर्वश्या सहावियोगमवाप एकनोऽग्नि रादावभवत् एकेन तत्र मन्वन्तरे त्रेधा प्रवर्तिताः इति श्रीविष्णुपुराणे चतुर्थे अंशे षष्ठोऽध्यायः। अथ सप्तमोऽध्यायः। जन्नुका गंगापान तथा जमदग्नि और विश्वामित्र की उत्पत्ति। श्री पराशर उवाच तस्याप्यायुर्धीमान मावसुरविभावसो सुताय शतायुतायु रतिसंज्ञा षट्पुत्रा अभवन् तथा मावसोर्भीमनाम पुत्रो अभवत् भीमस्य काञ्चनः काञ्चनासोहोत्रस्यापि जुः योऽसो यज्ञवाटमखिलं गङ्गां साम्प्लावितमवलोक्य क्रोधसंरक्तलोचनो भगवन्तं यज्ञपुरुषमात्मनि परमेण समाधिना समारोप्याखिलमेव गङ्गामपिबत् अथैनं देवर्षया प्रसादयामसु दुहितृत्वे चास्य गङ्गामनयत् जन्नोश्च सुमन्त्रुर्नाम पुत्रो अभवत् तस्यापि जगस्ततो बलकाश्वा तस्मात् कुशस्तस्यापि कुशाम्ब कुशनाभा धूर्तरजसो वसुश्चे चत्वारः पुत्रा बभूवुः तेषां कुशाम्बः शक्रतुल्यो मे पुत्रो भवेदिति तपश्चकार तं चोग्र तपसमवलोक्य मा भवत्यन्तो समस्तुल्यवेद्य इत्यात्मने वात्सेन्द्रपुत्रत्वमगच्छत् सा गाधिर्नाम पुत्र कौशिको अभवत् गाधिश्च सत्यवतीं कन्यामर्जयत्
तां च भार्गवं ऋचिको बभ्रेकाधिरप्यतिरोषणा याति वृद्धाय ब्राह्मणाय दातुमनच्छित्ते श्याम कर्णानामिन्दुवर्चसा मे नीलारङ्गहासमस्वानां सहस्रं कन्या शुल्कमया चत्त तेनाप्यषणां वरुणसकाशादुपलभ्य अश्वतीर्थोत्पन्नं तादृशमस्त्वसहस्रं दत्तम् ततस्तां रचेकः कन्यामुपयेमे रचेकश्च तस्या चरुमुपकत्यार्थं चकार तत्प्रसादितश्च तन्मात्रे क्षत्रवरपुत्रोपत्तये चरुमपरं साधयामास एषा चरुर्भवत्या अयमपरश्चरुस्त्वन्मात्रा सम्यगुपयोग्या इत्युक्त्वा वनं जगाम उपयोगकाले च तां माता सत्यवती माह पुत्री सर्व एवात्मपुत्रमते गुणमविलसते नात्मजाया भ्रातृगुणेष्वते वा विदितो भवते ते अतुर्हसे ममातिथ्यं चरुं दातुं मदीयं चरुमात्मनो युक्तं मत्पुत्रेण हि सकलभूमण्डलपरिपालनं कार्यं कियद्वा ब्राह्मणस्य बलवीर्यसम्पदेत्युक्त्वा सा स्वच्चरुमात्रे दत्तवते अथ वनादागत्य सत्यवती ऋषिरपश्यते आह चैनाति पापे किमिदतमाकर्ण्य भवत्या कृतमतिरौद्रं ते वपुर्लक्ष्यते नूनं त्वया तन्मात्रे सात्कृते चरुपयुक्तो न युक्तमेतत् मया हि तत्र चरो सकलैश्वर्यवीर्यशौर्यबलसम्पादितरोपिता त्वदीयचारमपिखिलशान्तिः ज्ञानतिक्षादिब्रह्माण्डगुणसम्पत् तच्च विपरीतं कुर्वत्यास्तवाति रौद्राधारणपालननिष्ठा क्षत्रियाचारः पुत्रो भविष्यति तस्याश्चोपशम रुचिर ब्रह्मणाचार इत्याकरणैव सा तस्य पादौ जग्राह प्रणिपत्य चैनमाह भगवन् यमैतज्ञानुष्ठानुष्ठितं प्रसादं मे कुरुमैवं विधं पुत्रो भवतु काममेवं विदा पुत्रे भवतु विनियुक्ते मुनिरप्याह एवमस्तु इति अनन्तरं चा जमदग्निमजीजनत तन्माता च विश्वामित्रं जनयामास सत्यवत्यपि कौशिकी नाम नद्ये अभवत् जमदग्निरक्ष्वाङ्कुवशोऽंसभवस् रेणुस्तनया रेणुकामुपयेमे तस्या चाशेषक्षत्रयहन्त्रारं परशुरामसंज्ञं भगवत सकललोकगुरोर्नारायणस्यांस जमदग्निरजीजनत विश्वामित्रपुत्रस्तु भार्गव एव शुनश्शेपो देवीर्दत्ता ततश्चात् देवरातन्नामभवत् ततश्चान्ये मधुच्छन्दसो धनञ्जय कृतदेवाष्टककच्छपाहारित काख्यां विश्वामित्रपुत्रा बभूवुः तेषां च बहूनि कौशिकगोत्राणि ऋष्यन्तरेषु विवाह्यान्यभवन् इति श्रीविष्णुपुराणे चतुर्थे अंशे सप्तमोऽध्यायः। अथ अष्टमोऽध्यायः। काश्यवंशकावर्णन। श्रीपराशर उवाच पूर्वसो ज्येष्ठपुत्रो यस्त्वायुर्नाम स राहो दुहितरमुपयेमे तस्यां या पञ्चपुत्रानुत्पादयामास नौषनक्षत्र वृद्धरम्बरजसा संज्ञे वानेना पञ्चमपुत्रो भूत् छत्रवृद्धात् सुहोत्रपुत्रो अभवत् काश्यकाश्यगृत्समादायस्त्रयस्तस्य पुत्रा बभूवः गृत्समदस्या शौनकश्चातुर्वर्ण्यप्रतिवर्तायिता भूत् काश्यश्च काशेयः काशीराजः तस्माद् राष्ट्रस्य दीर्घतपा पुत्रो अभवत् धन्वन्तरिस्तु दीर्घतपसा पुत्रो अभवत् स हि संसिद्धकार्यकरणसकलसम्भूतिष्वशेषज्ञानविद भगवता नारायणेन चातीत सम्भूतो तस्मै वरो दत्तः काशीराजगोत्रेऽवतीर्यतुमष्टदा सम्यगायुर्वेदं करिष्यसि यज्ञभागभुग् भविष्यसीति तस्य च धन्वन्तरेः पुत्रः केतुमान् केतुमतो भीमरथस्तथापि दिवो दासस्ततस्तापि प्रतर्दनः स च मद्रेण वंशविनाशनाशदेशेषु शत्रवोनेन जितः इति शत्रुजिदभवत् तेन च प्रीतिमतात्मपुत्रो वत्सवत्स इत्यादिभिहतो वत्सो अभवत् सत्यपरत्रयारितध्वजसंज्ञामवाप ततश्च कुवलया नामनाश्वमश्वं लेभे तथा कुवलयाश्वम् इत्यस्यां पृथिव्यां प्रथितः तस्य च वत्सस्य पुत्रो नरकनामा भवत् यस्यायमद्यापि श्लोको गीयते षष्टिवर्षसहस्राणि षष्टिवर्षशतानि च अलकादपरो नान्यो बुभुजे मेदनी युवा तस्यापलर्कस्य सन्नितिनामा भवदादब्जा सन्निते सुनीतस्तस्यापि सुकेतुस्तस्माच्च धर्मकेतुर्जज्ञेतश्च सत्यकेतु तस्मात् विभुवनस्ततः सुविभुस्ततः सुकुमारस्तस्यापि दृष्टकेतुस्ततश्च वीतिहोत्र तस्मात् भार्गो भार्गस्य भार्गभूमिस्ततश्चातुर्वर्णं पवित्रेत्येते काश्यभूभृतः कथिताः रजेस्तु सन्तते श्रूयताम् इति विष्णुपुराणे चतुर्थे अंशे अष्टमोऽध्यायः।
अथ नवमोऽध्यायः। महाराज रजि और उनके पुत्रों का चरित्र। श्री पराशर उवाच रजेस्तु पंचपुत्र शतान्यतुल बल पराक्रम साराण्यासन् देवासुर संग्रामारभ्ये च परस्पर वदेप्सवो देवाश्चासुराश्च ब्राह्मणमुपेत्य पप्रच्छो भगवन्नस्माकमत्र विरोधे कतरः पक्षो जेता भविष्यतीति। अथाह भगवान् येषामर्थे रजितारा युद्धो योत्सति तत्पक्षो जयतेति। अथ दैत्यरूपेत्य रजिरात्मसाहाय्यदानाभ्यार्थित प्राह योत्सोऽहं भवतामर्थे यद्याहमम राज्य यद्यार्भावतमिन्द्रो मिथ्याकरणे ततैरविहतं न वयमन्यथा वदिष्यामन्यथा करिष्यामो अस्माकमिन्द्रः। प्रह्लादस्तदर्थमेवायमुद्यम इत्युक्त्वा गतेष्वसुरेषु देवैरप्यासावनपतेरते। एवमेव उक्तिस्तेनापि च तथैवोक्ते देवेन्द्रियस्त्वं भविष्यसीति। समन्वीप्सितं रजिनापि देवसैन्यसहायेनानेन अनेकैर्महास्त्रैः सप्तदेशमहासुरबलं निषोदितम्। अथ जितारिपक्षश्च देवेन्द्रो रजचरणयुगलमात्मानं शिरसा निष्पीड्याः भयत्राणादन्नाद्दानाद् भवन्नस्मत्पिता शेषलोकानामुपतमोत्तमो भवान् यस्याहं पुत्रस्त्रिलोकेन्द्रः। स चापि राजा प्रहस्याः एव मत्स्वेव वंस्तन्तकर्मणीया हि वैरिपक्षादप्यनेकविधचातुर्वाक्यगर्भा प्रणतिरित्युक्त्वा स्वपुरं जगाम। शतक्रतुरपीन्द्रस्वचकार स्वार्याते तु रजो नारदार्षिचोदिता। रजपुत्रा शतक्रतुमात्मपिता पुत्रं समाचाराद्राज्यं याचितवन्तः। अप्रदानेन च विजितेन्द्रियमतिबलिनः स्वयमिन्द्रित्वं चक्रुः। ततश्च बहुतिथे काले हते ते बृहस्पतिमेकान्ते दृष्ट्वा अपहृतत्रैलोक्ययज्ञभागः। शतक्रतुरुवाच बदरीफलमात्रमप्यरसि ममाप्यायनाय पुरोडशखण्डं दातुमित्युक्तो बृहस्पतिरुवाच यद्येवं त्वयाहं पूर्वमेव चोदितस्यां तन्मया तदर्थं किम कर्तव्यम् इति अल्पे रेवाहुस्त्वां निजं पदं प्राप्य यिष्यताम्यव सिदाय तेषामनुदिनं माभिचारिकं बुद्धमिहोयाय शक्रस्य तेजो विवृद्धये। जुहावते चापि तेन बुद्धिर्मोहेना विभूयमाना ब्रह्मद्विषो धर्मत्यागिनो वेदाङ् पराङ्मुखा बभूवुः। ततस्तानपेतद्धर्माचार निद्रो जघान् पुरोहिताप्यायतेजताश्च शक्रो दिवमाक्रमत्। एतत्तदन्तस्य स्वपदच्च वनादारोहणं श्रुत्वा पुरुषः स्वपदभ्रंशं दौरात्म्यं च नाप्नोति। रम्भस्त्वनपत्यो भवत् छत्रवृद्धसुतः प्रतीक्षोरवधो भवत्। तत्पुत्र सञ्जयस्तस्यापि जयतस्तस्यापि विजयस्तस्माच्च जज्ञे कृतः। तस्य च हयद्धनो हयर्धनः सुतः सह देव तस्माद्ददीनस्तस्य जयत्सेनस्ततश्च संस्कृतिश्च। तत्पुत्रः क्षत्रधर्म इत्येते क्षत्रवृद्धस्य वंशाः। ततो नहुषवंशं प्रवक्ष्यामि इति विष्णुपुराणे चतुर्थे अंशे नवमोऽध्यायः। अथ दशमोऽध्यायः। ययाति का चरित्र। श्री पराशर उवाच यति ययाति संयत्या याति वियाति कृति संज्ञा नहुषस्य षट्पुत्रा महाबलपराक्रमा बभूवुः। यतिस्तु राज्यं नेच्छत् ययातिस्तु भूभृद् अभवत्। उशनश्च दुहितरं देवयानीं वर्षपर्वणीं च शर्मिष्ठामुपयेमि। अत्रानुवंशश्लोको भवति यदुं चातुर्वसुं चैव देवयानी व्यजायिता द्रुयं च नुं च पूर्वं च शर्मिष्ठा वर्षपर्वणि। काव्यशापा च कालेनैव यातिर्जरामवाप प्रसन्ना शुकवचन चाप स्वज्जरां संक्रामयितुं ज्येष्ठं पुत्रं यमदुमुवाच वत्स त्वन्मातामह शापादि यमकालेनैव जराममोपस्थिता तामह तस्यैवानुग्रहात् भवत सञ्चारयामि। एकं वर्षसहस्रमतिप्तोऽस्मि विषहिस्तद्वयसा विषयानाहं भोक्तुमिच्छामि। नात्र भवता प्रत्याख्यानं कर्तव्यमित्युस्ता यदुन्नेच्छतां जरामादातुं तं च पिता शशाप त्वत्प्रतुस्तीर्णा राज्यार्हा भविष्यतीति। अनन्तरं चातुर्वसं द्रुह्यमनुं च पृथिवीपतिर्जराग्रहणाय स्वयौवनप्रदानाय चाभ्यर्थयामास। तैरप्येकेन प्रत्याख्यातस्ततक्षापशाप। अथ शर्मिष्ठात्तनयमशेषकनीयांसं पुरुं तथैवाह स चाति प्रवणमते सुबहुमानं पितरं प्रणम्य महाप्रसादो यस्माकमित्युद्धार मविधाय जरां जग्राह।
स्वकीयं च यौवनं स्वपित्रे ददौ सोऽपि पौर्वं यौवनमासाद्य धर्माविरोधेन यथा कामं यथा कालोपपन्नं यथोत्साहं विषयांश्चकार सम्यक् च प्रजापालनमकरोत् विश्वाच्च देवयान्या च सहोपभोगं भुक्त्वा कामानामन्तं प्राप्स्यामित्यनुदिनम् उन्मनस्को बभूव अनुदिनं चोपभोगतः कामानतिरम्यामेने ततश्चैवमगायत न जातु कामानुपभोगेन शाम्यति हविषा कृष्णवर्त्मेन भोग्या एवाभिवृद्धये यत्पृथिव्यां व्रेहयवं हिरण्यं पशवस्त्रिया एकस्यापि न पर्याप्तं तस्मात् ऋणं त्यजेत् यदा न कुरुते भावं सर्वभूतेषु पापकं समदृष्टिस्थिता पुंसः सर्वासुखमया दिशः यादस्तिजा दुर्मतिर्भिया याजिर्यतिजिर्यतः तां तृष्णां सन्ति हेत्वाज्ञा सुखेनैवा विपूर्यते जिर्यन्ति जिर्यत केशा दन्ता जिर्यन्ति जिर्यतः धनाशा जीविताशा च जिर्यतोऽपि न जिर्यतः पूर्णवर्षा सहस्रं मे विषयासक्तचेतसः तथाप्यनुदिनं तृष्णा मम तेषुपजायते तस्मादेतामहं त्यक्त्वा ब्रह्मणामध्यायसं निर्द्वन्द्वो निर्ममो भूत्वा चरिष्यामि मगस्तः श्रीपराशर उवाच पुरोसकासाद्दादाय जरं दत्त्वां च यौवनं राज्ये विसिच्य पूर्वं च प्रयो तपसेवनं दिशि दक्षिणपूर्वस्यां तुर्वसुं च समादृशत् ततेच्चान्ता तथा दृष्टां दक्षिणायां ततो यदुम् उदेच्चान्ता तथैवानुं कृत्वा मण्डलिनो नृपान् सर्वपृथिवीपतिं पुरुं सोऽविसिच्यावनं ययौ इति श्रीविष्णुपुराणे चतुर्थे अंशे दशमोऽध्यायः। अथ एकादशोऽध्यायः यदुवंश का वर्णन और सहस्त्रार्जुन का चरित्र। श्री पराशर उवाच अतः परं ययाति प्रथमपुत्रस्य यदुर्वशमहं कथयामि यत्राशेषलोकनिवासो मनुष्यसिद्धगन्धर्व यक्षराक्षस गुह्यक किं पुरुषाप्सरस उरगविहगदैत्यदानवादित्यवसुरुद्रस्वामिन रुद्रदेवर्षिभिर्मुमुक्षुभिर्धर्मार्थकाममोक्षार्थिभिश्च तत्फललाभाय सदा विष्टुतो परिच्छेद्यमाहात्म्यांशेन भगवन्नारादिनो विष्णुरवतार अत्र श्लोकः यदुर्वंश नरः श्रुत्वा सर्वपापै प्रमुच्यते यत्रावतीर्णं कृष्णाख्यं परं ब्रह्मं निराकृतिः सहस्रजिक्रोष्टुनलनौष संज्ञाश्चत्वारो यदुपुत्रा बभूवुः सहस्रजित पुत्र शतजित् तस्य हेयहेहय वेणुहयास्त्रया पुत्रा बभूवुः हेहया पुत्रो धर्म तस्यापि धर्मनेत्रस्ततः कुन्तेः कुन्ते सजित् तदत्तनयो महिष्मान् योऽसो महिष्मानति पुरीं निवासयामास तस्मात् भद्रसेनस्ततो दुर्दमस्तस्मात् धनको धनकस्य कृतवीर्यकृताग्नि कृतधर्मकृतौजश्चत्वारः पुत्रा बभूवुः कृतवीर्यादर्जुन सप्तद्वीपाधिपतिर्बाहुः सहस्रो जज्ञे योऽसो भगवदंशमत्रिकुलप्रसूतं दत्तात्रेयाख्यमाराध्य बाहुः सहस्रमधर्मसेवा निवारणं स्वधर्मसेवित्वं रणे पृथ्वीजयं धर्मतश्चानुं पालनमारातेभ्यो अपराजयमखिलजगत्प्रख्यात पुरुषा च मृत्युमित्येतान्वताद्भिलिसच्च वान्लेभे च तेन यमशेषद्वीपवती पृथ्वी सम्यक् परिपालिता दशयज्ञसहस्राण्य सावयजत तस्य च श्लोकोऽद्यापि गीयते ननु नं कार्तवीर्यस्य गतिं यास्यान्ति पार्थिवा यज्ञैर्दान्यस्तपोभिर्वा प्रश्रयेण श्रुतेन च अनष्टद्रव्यता च स तस्य राज्ये भवत् एवं च 85 वर्षसहस्राण्यव्यवहातारोग्य श्रीबलं पराक्रमे राज्यमकरोत् माहिष्मत्यां दिग्विजयाद्भ्यगतो नर्मदा जाल जलावगान क्रीडातिपान मुदा कुले नायनत्नेन तेनाशेष देवदित्य गन्धर्वेस्य जोद्भूत मदावलेपोऽपि रावणः पशुरिव बद्ध्वा स्वनगैरन्तेरान्ते स्थापितः यश्च 85 वर्षसहस्रोपलक्षणकालावसाने भगवन्नारायणांशेन परशुरामेणोपसंहृतः तस्य च पुत्रशतप्रधानाः 5 पुत्रा बभूवुः शूरसेन वृषसेन मधुजयध्वजसंज्ञा जयध्वजाल तालजंगः पुत्रो अभवत् तालजंगस्य तालजंगाख्यं पुत्रशतमासीत् येषां ज्येष्ठो वेतिहोत्रस्तथान्यो भरतः भरताद्वृषः वृषस्य पुत्रो मधुरभवत् तस्यापि वृष्णे प्रमुखं पुत्रशतमासीत् यतो वृष्णे संज्ञामेतत् उपगतम् अवाप मधुसंज्ञा हेतुश्च मधुरभवत् यादवाश्च यदूनाम् उपलक्षणादिति इति श्री विष्णुपुराणे चतुर्थे अंशे एकादशोऽध्यायः। अथ द्वादशोऽध्यायः
यदुपुत्र क्रोष्टुकावृंश। श्रीपराशर उवाच क्रोष्टोस्तु यदुपुत्रस्यात्मजो ध्वनिनीवान् ततश्च स्वातिस्ततो ऋषङ्कोश्चित्ररथः ततः शयनाशशिबिन्दोश्चतुर्दश महारत्ने चक्रवर्त्यभवत् तस्य च शतसहस्रम् पत्नीनामभवत् दशलक्षसङ्ख्याश्च पुत्रा तेषां च पृथुश्रवा पृथुकर्मा पृथुकीर्ति पृथुयशः पृथुजयः पृथुदानः षट्पुत्रा प्रधान पृथुश्रवसश्च पृथुतमः तस्माद्दुशनायो वाजिमेधानां शतमाजहार तस्य च शतपतुर्नामः पुत्रो अभवत् तस्यापि रुक्मवचस्ततः परावृतो रुक्मेषु पृथुज्यामगवलित हरतसंज्ञास्तस्य पञ्चात्मजा बभूवुः तस्यायमद्यापि ज्यामगस्य श्लोको गीयते भार्यावस्यास्तु ये केचित् भविष्यन्त्यथवा मृता तेषां तु ज्यामगः श्रेष्ठः शैब्याप परिभो नृपः अपुत्रा तस्य या पत्नी शैब्या नाम तथाप्यसौ अपत्यकामोऽपि भयान् नान्या भार्यामविन्दतः स त्वेकदा प्रभूतरथत् दुर्गगजसम्वर्धत दारुणे महाहवे युध्यमानः सकलमेवारे चक्रमजयत् तच्चारिचक्रमपास्त पुत्रकलत्रबन्धुर्बलकोशं समधिष्ठानं परित्यज्य दिशः प्रतिविद्रुत्तम् तस्मिश्च विद्रुते त्रेत्रासो लौलायत लोचनयुगलं त्राहि त्राहि मां ताताम्बं भ्रातरित्याकुलविलापविधुरं सा राजकन्यारत्नमद्राक्षेत् तद्दर्शनाच्च तस्यामनुरागान्नुगतान् अन्तरात्मा सा नृपो चिन्तयत् साध्विदं ममापत्य रहितस्य वन्ध्या भर्तुं साम्प्रतं विधिना पत्याकरणम् कन्यारत्नमुपपादितं तदेतत् समुद्वहामीति अथ वै नाम स्यन्दनमारोप्य सुमधिष्ठानं नयामि तयेव देव्या शेव्या याहनमनुज्ञातं स समुद्वाहमेति अथेनामृथमारोप्य स्वनगरमगच्छत् विजयिनं च राजानमशेषपौरभृत्य परिजनामात्य समेता शेव्या द्रष्टुमधिष्ठानद्वारमागता सा चावलोक्य राज्ञः सर्वव्यापिनी पर्वतिनी कन्यामेषद्भूतामर्षस्फुरददरपल्लवा राजानमवोचत् अतिचपलचित्तात्र सन्दने केयमारोपितेति असावपत्यनाचो निच्युत्तर वचनोति भयात् तामाह स्नुतामयेमविते अथेनं शैव्योपाच नाहं प्रसूता पुत्रेण नानापत्न्या भवत्तव सुषुम्ना सम्बन्धता ह्येषा कथमेता सुतेन ते। श्रीपराशर उवाच इत्यामेषात् कोपकलुषितवचनमुपसिको विवेको भयादुरुक्तपरिहारार्थमिदवनमपतिराह यस्ते जनिष्यत आत्मजस्तत्स्येय मनागत तस्यैव यस्ते भार्या निरूपितेत्याकरणोद्भूत मृदुहासा तथेत्याह प्रविवेश च राज्ञा सहधिष्ठानम् अनन्तरं चातिशुद्धलग्नो राशङ्का वयवोक्त कृतपुत्रजन्मालभ गुणाद्वयसा परिणामोपगतापि शैव्या स्वल्पेरेवाहोग्नि गर्भमवाप कालेन च कुमारमजे जनतस्य च विदर्भ इति पिता नाम चक्रे साचितां स्नाशुस्सामुपयेमे तासां चासो कथकौशिके संज्ञौ पुत्रावजनयत् पुनश्च ततीयं रोमपादसंज्ञकम् पुत्रमजे जनद्यौ नारदादवाप्त ज्ञानवान् भावत् रोमपादा बभ्रुर्बोधते धित्रे कौशिक कौशिकस्यापि चेति पुत्रो भवति यस्य सन्ततौ चेष्टा भूपालाः प्रथा सुषुम्ना पुत्रस्य कुन्तिरभवत् कुन्ते दृष्टिदृष्टे निर्धते दशा हस्तस्ततश्च व्योम्ना तस्यापि जीमूतस्ततश्च विकृतितश्च भीमरथा तस्मान्नवरथस्तस्यापि दशरथस्ततश्च शकुनिः तत्तनयः करम्भिर्देवतारातु अभवत् तस्माद्देवक्षत्रस्तस्यापि मधुरमधो कुमारवंशाद्धनुरनो कुर्मिवः पृथ्वीपतिरभवत् ततश्चांसु तस्माच्च सत्त्वता ते सात्वता इत्येतां जयामगस्य सन्तति सम्यक् श्रद्धा समन्वितः श्रुत्वा पुमान् मैत्रेय्य स्वपापै प्रमुच्यते इति श्रीविष्णुपुराणे चतुर्थे अंशे द्वादशोऽध्यायः। अथ त्रयोदशोऽध्यायः सत्वत की संतति का वर्णन और सिमंतक मणि की कथा। श्री पराशर उवाच भजन भजन मान दिव्यांधक देवा वृद्ध महाभोज वृष्णे संज्ञा सत्व पुत्रा बभो बहु भजमानस्य निमित्त कृकण वृष्ण्यस्तथान्ये द्वैमात्राशतजित सहस्र जितयुत जित संज्ञास्त्र देवा वृद्धस्यापि बभ्रो पुत्रो अभवत् तयोश्चायं श्लोको गीयते यथैव शृण्मो दूरा सम्पश्यात्मात्कान्त्कात् बभ्रुश्रेष्ठो मनुष्याणां देवीर्देवा वृद्धस्तमा पुरुषा षट् च षष्टिश्च षट्सहस्राणि चाष्ट च
ते मृतत्वमनुप्राप्ता बभ्रो देवा वृद्धादपि महाभोगस्तुति धर्मात्मा तस्यान्वये भोजा मृत्तिका वपुरु निवासिनो मृत्तिका वरा बभूवुः वृष्णे सुमित्रो युधाजितस्य पुत्रामभूताम् ततश्चानमित्रस्तथा नमित्रान् निघ्नः निघ्नस्य प्रसेन सत्राजितो तस्य च सत्राजितो भगवान्नादित्य सखा अभवत् एकदा त्वं भो निधरितेरसंश्रया सूर्यसत्राजित्तुष्टाव तन्मनस्कतया च भास्वानविष्टया मानुग्नस्तत्सोतस्त्वा स्पष्टमूर्तिधरं चैनमालोक्य सत्राजित् सूर्यमाह यथैव व्योम्निं वन्यपिण्डोपमं त्वामपः पश्यं तथैवाग्जाग्रतो गतमप्यत्र भगवता किञ्चिन्ना प्रसादे कृतं विशेषमुपलक्ष्येण मिथ्यवे भुक्ते भगवता सूर्येण निजकण्ठात् उन्मुच्य सीमन्तकं नाम मणिर्वरमवाये कान्वेन्यस्तम् ततस्तामातग्नोर्जलं ह्रस्ववपुषमेषद्दा पिङ्गलं नयनामादित्यद्रक्षात् कृतप्रणिपातस्तवादिकं च सत्राजितमाह भगवानादित्य सहस्रं देधिर् वरस्मत्तोऽभिमतं प्रश्नेषु स च देवामणिरत्नमचायत स चापि तस्मै तद्दत्त्वा दधेति पतिरवियति साधिष्णः मारुरोह सत्राजिदप्यमलमणिरत्नसनातकण्ठतया सूर्य इव तेजोभिरशेषदिगन्तराण्युद्भासयन् द्वारकां विवेश द्वारकावासे जनस्ततामायन्तम् अवेक्षा भगवन्तम् आदिपुरुषं पुरुषोत्तमं भवनीं भारवतरणाय शंसेन मनुष्यरूपधारणं प्रणिपत्याह भगवन् भवन्तं द्रष्टुं नूनमयमादित्य आयातीत्युक्तो भगवानुवाच भगवान्नायमादित्य सत्राजितयमादित्य दत्त सीमन्तकाख्यं महामणिं रत्नं बिभ्रद्दत्रोत्पयाति तदैनं विश्रब्दा पश्येत्युक्तास्ते तथैव ददृशो स च तं सीमन्तकमणिमात्मनिवेशने चक्रे प्रतिदिनं तणिमणिरत्नमष्टो कनकभारान् स्रवते तत्प्रभावाच्च सकलमस्त्येव राष्ट्रस्योपसर्गान्नावृष्टिं व्यालाग्निचोरदुर्भिक्षादिभयं न भवति अच्युतोऽपि तद्दिव्यं रत्नमुग्रसेनस्य भूपतिर्योगमेतदति लिप्सां चक्रे गोत्रभेदभयाच्छक्तोऽपि न जहार सत्राजिदप्यच्युतो मामेतद्यथा नियसतीव त्वगर्म्या रत्नलोभात् भात्रे प्रसीनाय तद्रत्नमदात् तच्च शुचिना ध्रियमाणमशेषमेव सुवर्णस्रावादिकं गुणजातमुत्पादित्यन्यथा धारयन्त्येव हन्तीत्याजानसानोऽपि प्रसीनस्तेन कण्ठशक्तेन सीमन्तके नाश्वमारुह्याटव्यां मृगयामगच्छत् तत्र च सिंहाद् वधमवाप साश्वं च तं निहत्य सिंहोऽप्य मलमणिरत्नमाश्राय उग्रेणाय गन्तुं मद्युतः ऋक्षाधिपतिना जाम्बवता दुष्टो घाततश्च जाम्बवानप्यमलमणिरत्नम् आदाय स्वपिले प्राविवेश सुकुमारसंज्ञाय बालकाय च क्रीडनमकरोत् अनागच्छतस्मिन् प्रसेने कृष्णो मणिरत्नमपि लप्सितवान् स च प्राप्तवान् नूनमेतदस्य कर्मेत्यखिलम् एव यदुलोकं परस्परं कर्णाकर्णकथयत् विद्यलोकापवादवृतान्तश्च भगवान् सर्वयदोपसैन्यपरिवारवृतान् प्रसीन स्वापदवीमनुससारदर्श च स्वसमवेतं प्रसीनं सिंहेन विनिहतम् अखिलजनमध्ये सिंहपदर्शनकृत परिशुद्धि सिंहापदमनुससार ऋक्षपतिनिहतं च सिंहमत्यल्पे भूमिभागे दृष्ट्वा ततश्च तद्रत्नगौरवादृक्षस्याप्य पदान्नुययो गिरतते च सकलमेव तद्य यदौ सैन्यमवस्थाय तत्पदानुसारी ऋक्षबलिं प्राविवेश अन्तः प्रविष्टस्य धात्रा सुकुमारक मुल्लालयन्त्या वाणी सुस्राव सिंहप्रसेनमवधीत् सिंहो जाम्बवत्या हतः सकुमारकमारोदित्वा ह्येषस्यामन्तकः इत्याकरणोपलब्धस्य मन्तकुन्ता प्रविष्टः कुमारक्रीडन्यकी कृत्यं च धात्रा हस्ते तेजोभिर्ज्वाजल्यमानस्य मन्तकं ददर्श तं च स्यमन्तकाभिलषित चक्षुषमपूर्वपुरुषामगतं समवेक्षा धात्रे त्राहि त्राहीति व्याजहार तदार्थश्रवणानन्तरं चामरसपूर्णहृदयः सा जाम्बवान् जगम्म तयोश्च परस्परम् उद्धरतामरसयो युद्धमेकविंशतिदिनानि अभवत् तेजयुद्धसैनिकास्तत्र 17 दिनानि तन्निष्क्रान्ति मुदीक्षणवाणास्तस्थो अनिष्क्रमणे च मधुरिपु रसावश्यं विलेत्यन्तं नाशमवाप्तो भविष्यन्यथा तस्य जीवितः कथमेतावन्ति दिनानि शत्रुज्ये व्याक्षेपो भविष्यतीति कृताद्यवासाय द्वारकामागम्य हतः कृष्ण इति कथयामासु तद्बान्धवाश्च तत्कालोचितमखिलमुत्तरक्रियाकलापं चक्रु ततश्चास्य युध्यमानस्याति श्राद्धा दत्ता विशिष्टोपं पात्रयोक्ता न युक्तो यादिना श्रीकृष्णस्य बलप्राणपुष्टिरभूत्
इतरस्यानुदिनमति गरुडपुरुषा भेद्यमानस्य अतिनिष्ठुरप्राहार पातपीडिताखिलावयवस्य निराहारतया बलहानिरभूत् निर्जितस्य भगवता जाम्बवान् प्रणिपत्या व्याजहार सुरासुरगन्धर्वयक्षरक्षा सादित्य विरप्य अखिलर्भवान् जेतुं शक्यः किं तावनि गोचरैरल्पवीर्यैर् नरावयवस्भूतश्च तिर्यज्ञोऽन्यसूत्रभिः किं पुनरस्मद्देवश्यं भवतस्मत्स्वामिना रामेणैव नारायणस्य सकलजगत्पारायणस्यांसेन भगवता भवितव्यमित्युक्तस्तस्मै भगवान् अखिलावने भारावतारणार्थमवतारणं वाचचक्षे प्रीत्यभिवञ्जित करलतलस्पर्शेन चैनमपगत्य युद्धखेदं चकार स च प्रणिपत्य पुनरप्येनं प्रसाद्य जाम्बवतीं नाम कन्यां गृहागतार्घ्यभूतां ग्राह्यामास समन्तकमणिरत्नमपि प्रणिपत्य तस्मै प्रददौ अच्युतोऽप्यप्रते प्रणतास्तस्मादाग्राहमपि तन्मणिं रत्नमात्मसंशोधनाय जग्राह सह जाम्बवत्या सह द्वारकां जगाम भगवदागमनोद्भूत हर्षोत्कर्षस्य द्वारकावासी जनस्य कृष्णावलोकनास्तक्षणमेवावते परिणतवयसोऽपि नवयौवनमिवाभवत् दृष्टा दृष्टेति सकलयादवा श्रियश्च सभाजयामासु भगवानपि स्थानभूतमशेषं यादवं समाजे यथावदाचक्षे समन्तकं च सत्राजिते दत्त्वा मिथ्याभिशस्ते परिशुद्धिमवाप जाम्बवतीं चान्तःपुरे निवेशयामास सत्राजितपि मया स्याभूतमालिनमारोपितमिति जातसन्त्रामसुताम् सत्यभामां भगवते भार्यार्थं ददौ तां चाक्रूरकृतवरमशतधनवप्रमुखा यादवा प्राग्वारं बभूव ततस्तात् तत्प्रसादानवज्ञातमेवात्मानं मन्यमाना सत्राजितवैरानुबन्धं चक्रुं अक्रूरकृतवरमप्रमुखाश्च शतधन्वानमुच्चो अयमतीव दुरात्मा सत्राजितयोऽस्माभिः भवता च प्रार्थितो यामात्मजमस्मान् भवन्तं चापि गण्डय कृष्णाय दत्तवान् तदनमनेन जीवता घातहित्वेनं तन्महारत्नं सीमन्तकाख्यं त्वया किं न गृह्यते वयमभ्युपतत्यामो यद्यप्यतो परिवैरानुबन्धं करिष्यति वो मुक्तं तथेत्याह सा वाप्याह जतो गृहदग्धानां पाण्डुर्नयतानां विदितपरमार्थो भगवान् दुर्योधनप्रयत्नशैलित्यकरणार्थं कुल्यकरणाय वारणावतं गतः गते च तस्मिन् सुप्तमेव सत्राजितं शतधन्वां जगानमणिरत्नं च ददात् पितृवदामर्षपूर्णा च सत्यभामा शीघ्रं स्यन्दनमारूढां वारणावतं गत्वा भगवतेऽहं प्रतिपादित्यञ्छमताम् शतधनवास्मत्पिता व्यापादिस्तच्च सीमन्तकमणिरत्नमापहृतं यस्य स्वभासने नापहृतत्तिमिरं त्रैलोक्यं भविष्यते तदीयं तदेयापहासना तदालोच्येदत्र युक्तं तत्क्रियतामिति कृष्णमाह तया चैव मुक्ता परितुष्टान्तःकरणोऽपि कृष्ण सत्यभाम मामर्षताम्रनयन प्राह सत्ये सत्यं ममेशेवापहसना नाहमेतां तस्य दुरात्मनसह्ये न ह्यनुलङ्घ्य वरपादपं तत्कृतनीडाश्रयिणो विहङ्गमावद्यन्ते तदलमनुस्मात् पुरतः शोकप्रेरितवाक्य परिकरेण त्यक्त्वा द्वारकामपेत्याकान्ते बलदेवं वासुदेव प्राह मृगयागतं प्रसीनमटव्यां मृगपतिर्जगान् सत्राजितवयोधनास्तन्वान्निधनं प्रापितः तदुभयविनाशात् तन्मणिरत्नम् अवाभ्यां सामान्यं भविष्यतीति तदुष्ठितारुह्यतां रथशतधन्वनानिधनायुध्यमः कुर्वित्यभिहता सदेति समन्वत्स्वान् कृतोद्यमो च ताभावो लभ्या शतधन्वा कृतवार्माण्युपेत्य पाष्णे पूरणकर्मनिमित्तमचोदयत् आह चैनं कृतवर्मा नाहं बालदेव वासुदेवाभ्यां सह विरोधाय लमित्युक्तश्चाक्रूरमचोदयत् आसावप्याह न हि कश्चित् भगवता पादप्रहार परिकम्पित जगत्त्रहीणसुर रिपुवनिता वेदव्यकारिणा प्रबल रिपुचक्रा प्रतिहत चक्रेण मदमुदितनयनावलोकिताखिल निशातनेनानित घोरवेदवारणापकर्षणा विकृत महिमो सुरशीर्णशीर्णा च सह सकल जगद्वन्द्या नामरणवर्णापि योद्धुं समर्थ किं तामहं तदन्यः शरण अभिलषतामित्युक्त शतधनुराह यद्यस्मत्परित्राणसमर्थं भगवानात्मानं मदिगच्छति तदयमस्मत्तावस्मणिं संगृह्य रक्षितामिति एवमुक्ता सोऽप्याह यद्यन्त्यामप्यवस्थायां न कस्मैच्चित् भगवान् कथयिष्यति तदमहेतं गृहीष्यामीति तथेत्युक्ते चाक्रोस्तत्तन्मणिरत्नं जग्राह शतधनुरप्यत्तुलङ्गवेगां शतयोजनवाहिनीं भडवमानारूपकान्ता शैवत्तु सुग्रीव मेघपुष्पबलाहलकाश्व चतुष्टयुक्तरथस्तुतौ बलदेव वासुदेवोत्तमनुप्रयातौ सा च बाढवासतयोजनप्रमाणमार्गमातीता पुनरपि वाह्यमाना मिथिलावनद्देशो प्राणान् सर्ज
शतधनुरपितां परित्यज्य पदातिरेवाद्रवयत् कृष्णोऽपि बलभद्रमाः तावदत्र सिन्दने भवता स्थेयमः मेनमधमाचारं पदातिरेव पदातिमनुगम्य यावद्धातयिष्यामि अत्र हि भूभागे दृष्टदोषा सभया अतो नैतिष्वा भवते मम भूमिभागमुल्लङ्घनीया तथेत्युक्त्वा बलदेवो रथ एव तस्थौ कृष्णोऽपि द्विक्रोशमात्रं भूमिभागमनुसृत्य दूरस्थितस्यैव चक्रं छित्त्वा शतधनुशिरश्चिच्छेद तच्छरीराम्बरे दाशु च बहुप्रकारं मनिविच्छन्नपि सीमन्तकमणिं नावापयदा तदोपगम्य बलभद्रमाः वृथे वास्माभिः शतधनुघातितो न प्राप्तमखिलजगत्सारभूतं तन्महारत्नं सीमन्तकख्यामित्याकरणोद्भूतकोपो बलदेवो वासुदेवमाह धिक्त्वां यस्त्वमेवर्मर्थं लिप्तुरित्यच्यते भ्रातृत्वान्मया क्षान्तं तदयं पान्थस्वेच्छया गम्यतान्न मे द्वारकया न त्वया न च शेषबन्धुवे कार्यमलमलं वेदादिममाग्रतोऽल्पेमस्य सशपतेरित्याक्षिप्य तत्कथां कथञ्चित् प्रसाद्य मानोऽपि न तस्थौ सा विदेह पुरीं प्रविवेश जनकराजश्चार्घ्यपूर्वमेकं मेनं गृह्यं प्रवेशयामास स तत्रैव च तस्थौ वासुदेवोऽपि द्वारकामाजगाम यावच्च जनकराजगृहे बलभद्रोऽवतस्थे तावद्धर्तराष्ट्रो दुर्योधनस्तत्सकाशात् गदाशिक्षामशिक्षयत् वर्षत्रयान्तरे च बभूग्रसेन प्रभृतिभिः यादवेर्न तद्रत्नं कृष्णेनापहृतमिति कृतावगते वैदेहनगरीं गत्वा बलदेव सम्प्राप्त्यागच द्वारकामानीतः अक्रूरोऽप्युत्तं मणिं समद्भूतसुवर्णेन भगवद्ध्यानपरो नवरतं यज्ञान् याज सवनगतो हि क्षत्रियवशो निर्गन्धब्रह्मः भवतीत्येवं प्रकार दीक्षाकवचं प्रविष्ट एव तस्थौ 62 तन्मणिं प्रभावात् त्रोपसर्गदुर्भिक्षमारिकामरणादिकं नाभूत् अथा क्रूरपक्षीये भोजे शत्रुघ्ने स्तास्त्व प्रपौत्रे व्यापादिते भोजे सह क्रूरो द्वारकामपायाक्रान्ता तदपक्रान्ते दिनादारभ्य त्रवोपसर्गदुर्भिक्ष व्यालाना वृष्टिमारिकाद्युपद्रवा बभूवुः अथ यावत् बलभद्रोग्रसेन समिवेतो मन्त्रसममन्त्रयत् भगवानुरागिकरकेतन किमितुकेतमः प्रचुरोपद्रवागमनेन एतद् आलोच्यतामित्युक्तेरन्दकनाम यादवृद्धः प्राह अस्याक्रूरस्य पिता स्वफल्को यत्र यत्राभूत् तत्र तत्र दुर्भिक्षा मारिकामनादृष्टिकं नाभूत् काशीराजस्य विषहेत्वनावृष्टा च स्वफल्को नीतः ततश्च ववर्षः काशीराजपत्न्याश्च गर्भे कन्यारत्नं पूर्वमासीत् सा च कन्या पूर्णेऽपि प्रसूतिकाले नैव निश्चक्राम एवं च तस्य गर्भस्य 12 वर्षाणि न निष्क्राम्यतो ययोः काशीराजस्ततामात्मजां गर्भस्थामाह पुत्रे कस्मान्न जायसे निष्क्रम्यता मास्यं ते द्रष्टुमिच्छामि एतां च मातरं किमिति चिरं क्लेशसेत्युक्त्वा गर्भस्थैव व्याजहार तात यद्येकैकां गां दिने दिने ब्राह्मणाय प्रयच्छसे तदा अहम् अन्यस्त्रीभिर्वर्षेऽस्मात् गर्भात् तावद् अवश्यं निष्क्रमिष्यत् इत्येतद्वचनमाकर्ण्य राजा दिने दिने ब्राह्मणाय गां प्रदात् सा पितावता कालेन जाता ततस्तस्या पिता गान्धिनीति नामं चकार तां च गान्धिनी कन्या स्वफलकायोपकारिणे गृहमागतार्घ्यभूतां प्रादात् तस्थामयमक्रूर स्वफलकाज्जज्ञे तस्यैवं गुणामिथुनादुत्पत्तिः तत्कथमस्य नपक्रान्ते दुर्भिक्षमारिक उपद्रवा च भविष्यन्तेति तदत्रयमत्र नीयतामलमते गुणवत्यपराधान्वेषणेनेति यदुवृद्धस्यान्तकस्ते तद्वचनं माकर्णकेशवोग्रसेन बलभद्र उपोगरमयुधुभिः कृतापराधाति क्षुरैभयं दत्त्वा स्वफलकपुत्र स्वपुरम् आनीतः तत्र चागतमात्रम् एव तस्यासिमन्तकमणि प्रभावादना वृष्टिमाकारे दुर्भिक्षाभ्यालाद्युपद्रवोपशमां बभूवुः कृष्णश्चिन्तयामास स्वल्पमेतत्कारणं यदयं गादिन्यां स्वफलकेनाक्रूरो जनितः सुमहाश्चायमनावृष्टे दुर्भिक्षमारिकाद्युपद्रव प्रतिषेधकारी प्रभावः तन्नूनमस्य सकाशे सा महामणिः सीमन्तकाख्यस्तिष्ठते तस्य एवं विधा प्रभावा श्रूयन्ते अयमपि च यज्ञादनन्तरं मन्यत्कृत्वन्तरं तस्यानन्तरमन्यद्यानन्तरम् आजस्त्रम् अविच्छन्नं यजते ते अल्पोत्पादनं चास्यान् संयतस्त्रास्तो मणिवरतिष्ठतेति किताध्यस्वसायोन्यप्रयोजनमुद्दिश्य सकल यादव समाजमात्मगृह एवाचीकरत् तत्र चोपविष्टेष्वखिलेषु यदसु पूर्वं प्रयोजनमुपन्यस्य पर्यवस्थिते च तस्मिन् प्रसङ्गान्त परिहास कथामक्रूरेण कृत्वा जनार्दन क्रूरमाः
शतधन्वना तदमखिल जगत्सारभूतं सीमन्तकं रत्नं भवतः समर्पितं तदशेषराष्ट्रोपकारकं भवत्सकाशे तिष्ठतु तिष्ठतु सर्व एव वयं तत्प्रभावफलभुजा किं त्वेष बलभद्रोऽस्मान्नाशङ्कितं वांस्तदस्म प्रीतये दर्शहेत्वित्यभिधाय जोषं स्तुते भगवती वासुदेवे सरत्नसोचिन्तयत् किमत्रानुष्ठेयमन्यथा चेदब्रवीम्यहं तत्केवलाम्बरजते दुर्धानमन्विष्यन्तो रत्नमेते द्रक्ष्यन्ति अतिविरोधो न क्षेम इति सञ्चित्य तमखिलजगत्कारणभूतं नारायणं महाक्रूर भगवन्ममेतत्स्यमन्तकरत्नं शतधनुषा समर्पितमगपगते च तस्मिन्नत्यः स्वापरश्वो वा भगवान् याचहिष्यतेति कृतमतिरति कृच्छेण तेवान्तं कालं वधारयम् तस्य च धारणक्लेशानाहमशेषोपभोगश्वसङ्गिमानसो न वेद्मे स्वसुखौ कलामपि एतावन्मात्रमप्यशेषाय राष्ट्रोपकारे धारयितुं न शक्नोति भवान् मन्यत इत्यात्मना न चोदितवान् तदिदं स्यमन्तकरत्नं गृह्यतामिच्छितास्याभिमन्तं तस्य समर्प्यताम् ततः स्वोदरवस्त्राणि गोपितमलिकलगुन्तकः समुद्गतं प्रकटीकृतवान् ततश्च निष्काम्य समन्तकमणिं तस्मिन्नतुकूलसमाजे मुमोच भुक्तमात्रे च तस्मिन्नतिकान्त्या तदखिलमस्तानमुद्योतितम् अथाह क्रूर स एष मणिः सद्धन्वान् अस्माकं समर्पिता यस्यायं स एनं गृह्णातु इति तमालोक्य सर्वयादवानां साधु साध्वीति विस्मितमनसां वाचो श्रूयन्ता तामालोक्यातीव बलभद्रो ममायमुच्येतेनैव सामान्य सामान्यवीप्सिता इति कृतस्पृहो अभूत् ममैवायं पितृधनमित्यमितेव च सत्यभामापि स्पयाञ्चकार बलसत्यावलोकान् कृष्णौ अपि आत्मानं गोचक्रान्तरावस्थितमेव मेने सकलदयादवं समक्षं चाक्रूरमाहम् एतद्देमणिरत्नमात्मसंशोधनाय एतेषां यदूनां मया दर्शितम् एतच्च मम बलभद्रस्य च सामान्यं पितृधनं चेतसत्यं सत्यभामाय नान्यस्ते तत् एतच्च सर्वकालं शुचिना ब्रह्मचर्यादिगुणवतां ध्रियमाणमशेषराष्ट्रस्योपकारकं शुचिना ध्रियमाणमाधारमेव महन्ते अतो अहम् अस्य षोडशस्त्री सहस्र परिग्रहाद् असमर्थो धारणे कथमेतत् सत्यभामा स्वीकरोति आर्यबलभद्रेणापि मदिरापानाद्यशोप शेषोपभोगपरित्यागा कार्त्यः तदलं यद्लोकोऽयं बलभद्र अहं च सत्या च त्वं दानपते प्रार्थयाम तद्भवानेव धारयितुं समर्थः त्वद्धृतं चास्य राष्ट्रस्योपकारकम् तद्भवान् शेषराष्ट्रानिमित्तमेतत्पूर्ववद्धारवत्यन्यत्र वक्तव्यमित्युक्तौ दानपतिस्तथित्याह जग्राह च तन्महारत्नम् ततः प्रभृत्य क्रूरः प्रकटेनैव तेनातिजाज्वल्यमानेनात्मकण्ठावसक्तेनादित्य इवांशुमाली चचार एतेतद् भगवतो मिथ्याभिषस्तिक्षालनं या स्मरति न तस्य कदाचित् दल्पापि मिथ्याभिषस्तिर्भवति अव्याहताखिलेन्द्रियाखिलपापमोक्षमवाप्नोति इति श्रीविष्णुपुराणे चतुर्थे अंशे त्रयोदशोऽध्यायः। अथ चतुर्दशोऽध्यायः। अनमित्र और अंधक के वंश का वर्णन। श्री पराशर उवाच अनमित्रस्य पुत्र शनिर्नामाभवत् तस्यापि सत्यकः सत्यकात् सात्यकीर् युयुधानात् परनामा तस्मादपि संजयः तत्पुत्रश्च कुणिकुणैर्युगन्धरः इत्येते शयनीयाः अनमित्रस्यान्वये प्रश्ने तस्मात् स्वफल्क तत्प्रभाव कथित एव स्वफलकस्यान्त कनीयश्चित्रको नाम भ्राता स्वफलकादक्रूरो गादिन्यनामभवत् ततोपद्रुमत मृदामृद विश्वारी मजेयगिरे छत्रोपक्षत्र शतग्नारिमर्दन धर्म दृगदृष्ट धर्म गंध मूज प्रवाह प्रतिवाहख्या पुत्राः सुतराख्या कन्या च देववानुपदेवश्चाक्रूरपुत्रौ पृथु विपृथु प्रमुखाश्चित्रकस्य पुत्र बहवो बभूवुः ककुब जमान शुचिक कंबल बर्हिषाख्या तथान्धकस्य चत्वारः पुत्रा कुकुराधृतः तस्माच्च कपोतरो मा ततश्च विलोमा तस्मादपि तुम्बुरुसखो भवदनुसंज्ञश्च अनुरानकदुन्दुभे ततश्चाभिजित् अभिजितः पुनर्वसु तस्याप्याहुक आहुके च कन्या आहुकस्य देवकोग्रसेनो द्वौ पुत्रौ देववानुपदेवः सह देवो देवरक्षितश्च देवकस्य चत्वारः पुत्राः तेषां वृकदेवोपदेवा देवरक्षिता श्रीदेवा शान्तिदेवा सहदेवा देवकी च सप्तभगिन्यः ताश्च सर्वा वसुदेव उपयेमे उग्रसेनस्यापि कंसन्यग्रोध सुनामान काव्य शंकुश भूमिराष्ट्रपाल युद्ध तुष्टि संतुष्टित्म संज्ञाः पुत्रा बभूवुः कंसा कंसवती सुतनुराष्ट्र पालिता उवाश्चोग्रसेनस्य तनूजाः कन्याः
भजमाना च विदुरथ पुत्रोऽभवत् विदुरथाच्छुरः शूराच्छमे शमिनः प्रतिछत्र तस्माच्च स्वयं भोजस्ततश्च हदिकः तस्यापि कृतवर्म शतधनुर्देवादिर्हदेवगर्भाद्याः पुत्रा बभूवुः देवगर्भस्यापि शूरः शूरस्यापि मारिषा नाम पत्न्यभवत् तस्यां चासौ दशपुत्रान् न जयन् द्वद्वयसुदेव पूर्वान् वसुदेवस्य जातमात्रस्यैव तद्गृहे भगवद्दशावतारस्य मव्याहत दृष्टा पश्यद्भिर्देवैर्दिव्यानकदुन्दुभयो वादिताः ततश्चासावन् कन्दुकाभिः संज्ञाम् अवाप तस्य च देवभागदेवश्रवोष्टक ककुश्चक्रवत्सधारक सञ्जय श्याम शमिककण्डूष संज्ञा नवभ्रातरौ अभवन् पृथा श्रुतदेवा श्रुतकीर्तिः श्रुतस्रवा राजादिदेवी च वसुदेवादीनां पञ्चभगिन्यो भवन् शूरस्य कुन्तिर्नाम सखाभवत् तस्मै च पुत्राय प्रथमात्मजां विधिना शूरो दत्तवान् तां च पाण्डुरुवाह तस्यां च धर्मानिलेन्द्रे युधिष्ठिरभीमसेनार्जुनाख्यस्त्रयः पुत्रा समुत्पादिता पूर्वमेवानुगूढायाश्च भगवत्या भास्वता कानीनः कर्णो नाम पुत्रो अजन्यत् तस्याश्च सपत्नी माद्री नामाभूत् तस्यां च नासत्यदस्राभ्यां नकुलसहदेवो पाण्डो पुत्रो जनितो श्रुतदेवां तु वृत्तधर्मा नाम कारुष उपयेमे तस्यां च दन्तवक्रो नाम महासुरो जज्ञे श्रुतकीर्तिमपि केकया राज उपयेमे तस्यां च सन्तर्दनादयः कैकेय्या पञ्चपुत्रा बभूवुः राजाधिदेव्यामावन्त्यो विन्दानुविन्दौ ज्ञायते श्रुतस्रवसमपि चेदिराज्यौ दमघोषनामोपयेमे तस्यां च शिशुपालमुत्पादयामास सा वा पुरमप्युद्धार विक्रमो दैत्यानामादिपुरुषो हिरण्यकशिपुरभवत् यश्च भगवता सकललोकगुरुणा नरसिंहेन घातितः पुनरपि अक्षयवीर्यशौर्यसम्पात् पराक्रमगुणसामाक्रान्त सकलत्रैलोक्येश्वर प्रभावो दशाननो नामाभूवोत् बहुकालोपभुक्त भगवत्सकाशा वाप्त शरीरपातोद्भव पुण्यफलो भगवता राघवरूपिणा सोऽपि निधनमुपवादितः पुनश्चेदिराजस्य दमघोषस्यात्मजः शिशुपालनामाभवत् शिशुपालत्वेऽपि भगवतो भूभारावतारणवतीर्णं शस्यपुण्डरीकनयनाख्यस्योपरि द्वेषानुबन्धितमिति राञ्चकार भगवता च सा निधनमुपनयि तत्ततस्त्रैव परमात्मभूते मनस एकाग्रतया सायुज्यमवाप भगवान् यदि प्रसन्नो यथा विलसितं ददाति तथा अप्रसन्नोऽपि निघ्नं स्थानं प्रयच्छति इति श्रीविष्णुपुराणे चतुर्थे अंशे चतुर्दशोऽध्यायः। अथ पंचदशोऽध्यायः। शिशुपाल के पूर्व जन्मांतरों का तथा वसुदेव जी की संतति का वर्णन। श्री मैत्रेय उवाच हिरण्यकशिपुत्वे च रावणत्वे च विष्णुना अवाप निहतो भोगा न प्राप्य न मरैरपि न लयं तत्र तेनैव निहत स कथं पुनः सम्प्राप्त शिशुपालत्वे सायुज्यं शाश्वते हरौ एतदिच्छाम्यहं श्रोतुं सर्वधर्मभृतां वर कौतूहलपरेण तत्पृष्टो मे वक्तुमर्हसि। श्रीपराशर उवाच दैत्येश्वरस्य वदायाखिललोकोत्पत्तिस्थितिविनाशकारिणा पूर्वं तनुग्रहणं कुर्वता नृसिंहरूपमाविष्कृतं तत्र च हिरण्यकशिपोर्विष्णुरयमित्येन मनस्य भूत निरतिशयतपुण्यसमुद्भूतमेतत् सत्त्वजातमिति रज उद्रेक प्रेरितैकाग्र मति तद्भावान योगा ततो वाप्त बत हेतु किम निरतिशयामेवाखिल त्रैलोक्याधिक्य धरणीं दशाननत्वे भोग संपादमवाप न तु स तस्मिन् नादादे धने परब्रह्मभूते भगवत्यानालम्बिनी कृते मनस्तत्तल्लयमवाप एवं दशाननत्वेङ्ग्य अंगपराधीनतया जानकी समासक्त चेतसा भगवता दाशरथि रूपधारिणा हतस्य तद्रूप दर्शनमेवासीत् नायमच्युत इत्यासक्तिर्विपद्यन्तः कर्णे मानुष बुद्धिरेव केवलमस्याभूत पुनरप्यच्युत विनिपात मात्र फलखिल भूमंडल श्लाघ्य चेदिराजकुले जन्म अव्याहते स्वर्ग्य शिशुपालत्वेप्यवाप तत्र त्वखिलानामेव सा भगवन्नाम्नां त्वहंकाराणाम् अभवत् ततश्च तत्कालकृतानां तेषामशेषाणाम् एवाच्युतानां नाम्नां मनवर्तमेका जन्मासु वर्धित विद्वेषानुबन्धचित्तो विनिन्द्य सन्तर्जनादिशूचामकरोत् तच्च रूपमुत्फुल्ल पद्मदलामलाजक्ष मृत्युज्ज्वलपीत वस्त्रधार्य मलकिरीटकेयूरहार कण्टकादिशोभितमुदार चतुर्बाहु शङ्खचक्र गदाधर मतिप्रारूढ वैरानुभावट्टडन भोजन स्नानासन शयनादिष्व शेषावस्थानेन्तरेषु नान्यं त्रयोपायवस्त्या चेतसः
ततस्तमेवाग्नो शेषुश्चायतमेव हृदयेन धारयान्नामात्मवधाय यावत् भगवत्तच्चक्रांशुमालोज्ज्वल मक्षयस्तेजस्वरूपम् ब्रह्मभूतमपगता द्वेषादिदोषम् भगवन्तमद्राक्षेत् तावच्च भगवच्चरणेनाशु व्यपादितस्तस्मादग्धा खिलाघ्रसञ्चयो भगवतान्तमुपनीतस्तस्मिन्नेव लयमुपययो एतदावखिलं मया विहतम् अयं हि भगवान् कीर्तितश्च संस्मृत्य द्वेषानुबन्धनेनापि अखिलसुरासुरादिदुर्लभं फलं प्रयच्छति किमुत सम्यक् भक्तिमतामिति वासुदेवस्य त्वान्नकदुन्दुभे पौरवीरोहणि मदिराभद्रा देवकी प्रमुखा बह्वयः पत्न्यो भवन् बलभद्रा षट्सारण दुर्मदादिन पुत्रा रोहिण्या मानकदुन्दुभिरुत्पादयामास बलदेवोऽपि रेवत्यां विषठोल्मुल्को पुत्रा वजनयत् साष्टिरमाष्टिरसत्यधृति प्रमुखाः सारणात्मजा भद्राश्वभद्रबाहु दुर्दमभूताद्या रोहिण्या कुलजानन्दोपनन्दकृतकाद्या मन्दिरायास्तनया भद्रायाश्चोपनिदिदागाद्या वैशाल्यां च कौशिकमेकमेवाजनयत् आनकदुन्दुभिर्देवक्यामपि कीर्तिमुत्सुषोणदायु भद्रसेनर्जुदास भद्रदेवाख्या षट्पुत्रा जज्ञिरेताश्च सर्वानेव कंसो घातितवान् अनन्तरं च सप्तमं गर्भमर्धरात्रे भगवत्प्रहिता योगनिद्रा रोहिण्या जठरमाकृष्य नीतवती कर्षणाच्च सवापे संकर्षणाख्या मगमत् ततश्च सकलजगन्महातरुमूलभूत भूतभविष्यदादि सकलसुरासुरमुनिजनमनसामप्य गोचरोब्ज भव प्रमुखे रणलामुखे प्रणम्या वनिबहारणाय प्रसादितो भगवानादिमध्यनिधनो देवकी गर्भमवततार वासुदेव तत्प्रसाद विवर्धमानो रुहिमा च योगनिद्रानन्द गोपपत्न्या यशोदायाः गर्भमधिष्ठितवते सुप्रसन्नादित्यचन्द्रादिग्रहमव्यालत भयम् स्वस्थमानसमखिलं नवत् जगत् पास्ता धर्म भवतं तस्मिश्च पुण्डरीकनयने जायमाने जातेन चातेनाखिलमेवेतत् सन्मार्गवर्ते जगदक्रियत् भगवतोऽप्यत्र मर्त्यलोकेऽवतीर्णस्य षोडशसहस्राण्येकोत्तरशताधिकानि भार्याणामभवन् तासां च रुक्मणी सत्यभामा जाम्बवती चारुहासिनी प्रमुखा रिष्टो पत्न्यः प्रधाना बभूवुः तासु चाष्टवसुतानि लक्षं च पुत्राणां भगवानखिलमूर्तिरनादिमान् जनयत् तेषां च प्रद्युम्न चारुदेष्ण स्तम्भदशत्रयोदश प्रधानाः प्रद्युम्नोऽपि रुक्मणिस्तनयां रुक्मवतीं नामोपयेमे तस्यामनिरुद्धो जज्ञे अनिरुद्धोऽपि रुक्मिण्ण एव पौत्रीं सुभद्रां नामोपयेमे तस्यामस्य वज्रो जज्ञे वज्रस्य प्रतिबाहुस्तस्यापि सुचारुः एवमनेकशतसहस्रं पुरुषसङ्ख्यकं यदकुलस्य पुत्रसङ्ख्या वर्षशतैरपि वक्तुं न शक्यते यतो हि श्लोकाविमामत्र चरितार्थौ तिस्रकोट्या सहस्राण्यामष्टाशीतिशतानि च कुमाराणां गृहाचार्यश्चापयोगे सुतेरता साङ्ख्यानं यादवानां क करिष्यति महात्मनां यत्रायुता नमायुक्तं लक्षणेस्तातिस्दाहुकः देवासुरे हता ये तु दैत्ययासु महाबलाः उत्पन्नस्ते मनुष्येषु जनोपद्रवकारिणः तेषामुत्सादनार्थाय भुविं देवायतो कुले अवतीर्णा कुलशतं यत्रैकाभ्यधिकं द्विजः विष्णुस्तेषां प्रमाणे च प्रभुत्वे च व्यवस्थितः निदेशस्थायिनस्तस्य वव्रधुस्तर्वयादवाः इति प्रसूतिं वृष्णीनां यः शृणोति नरः सदा सा सर्वैपातकैर्मुक्तो विष्णुलोकं प्रपद्यते इति श्रीविष्णुपुराणे चतुर्थे अंशे पञ्चदशोऽध्यायः। अथ षोडशोऽध्यायः। तुर्वसुके वंश का वर्णन। श्री पराशर उवाच इत्येषः सामसस्तस्ते यदुर्वंशं कथितः अथ तुर्वसुर्वंशमवधारय। तुर्वसुर्वह्नेरात्मजः वह्निर्भागो भार्गाद्भानुततश्च त्रयीसानुतस्माच्च करन्दमतस्तस्यापि मरुतः सोनपत्यो भवत् ततश्च पौरवं दुष्यन्तं पुत्रमकल्पयत् एवं ययाति शापात् तद्वंशः पौरवमेव वंशं समाश्रितवान्। इति श्रीविष्णुपुराणे चतुर्थे अंशे षोडशोऽध्यायः। अथ सप्तदशोऽध्यायः। द्रुह्यो वंश। श्रीपराशर उवाच द्रुह्योस्तु तनयो बभ्रुः बभ्रुः सेतुः सेतुपुत्र आरब्धनाम आरब्धस्यात्मजो गान्धारो गान्धारस्य धर्मो धर्मात् घृतः घृतात् दुर्मदस्ततः प्रचेता प्रचेतसः पुत्रः शतधर्मो बहुलानां म्लेच्छानामुदिच्यानाम् अधिपत्यम् अकरोत्। इति श्रीविष्णुपुराणे चतुर्थे अंशे सप्तदशोऽध्यायः। अथ अष्टादशोऽध्यायः। अनुवंश।
श्रीपराशर उवाच ययातिश्चतुर्थः पुत्रस्यानुसभानः चक्षु परमेश संज्ञास्त्रयः पुत्रा बभूवुः सभानलपुत्रः कालानलः कानानलात् सृञ्जयः सृञ्जयात् पुरञ्जयः पुरञ्जयात् जन्मेजयः तस्मान् महाशालः तस्माच्च महामनाः तस्मादुषेण रतितूक्षु द्वौ पुत्रा वपुत्नौ उशीनरस्यापि शिबिनृग नरकृमिवर्माख्या पञ्चपुत्रा बभूवुः पृषदर्भस्तुवीरकेकयं मद्रकाश्वाश्चत्वारश शिबिपुत्रा तितिक्षोरपि रुद्रदहः पुत्रो अभूत् तस्यापि हेमो हेमस्यापि सुतपाः सुतपस्सश्च बलिः यस्य क्षेत्रे दीर्घतमः साङ्ग वङ्गकलिङ्गसूयपौण्ड्राख्यं वालेयं छत्रमजन्यतः तन्नाम सन्तति संज्ञाश्च पञ्चविषया बभूवुः अंगादनपानस्ततो दिविरथ तस्माद्धर्मरथः ततश्चित्ररथो रोमपादसंज्ञः यस्य दशरथो मित्रं जज्ञे यस्याजपुत्रो दशरथः शान्ता नाम कन्यामनपत्यस्य दुहितृत्वे युयोज रोमपादा चतुरङ्ग तस्मात् पृथुलाक्षः ततश्चक्मो तश्चम्पां निवेशयामास चम्पस्य हर्यङ्गो नामात्मजो अभूत् हर्यङ्गाद् भद्ररथो भद्ररथाद् बृहद्रथो बृहद्रथाद् बृहत्कर्मा बृहत्कर्मणश्च बृहद्भानो तस्माच्च बृहन्मना बृहन्मनसो जयद्रथः जयद्रथो ब्रह्मक्षत्रान्तरालसम्भूत्यां पत्न्यां विजयं नाम पुत्रम् अजीजनत् विजयश्च धृतिं पुत्रमवाप तस्यापि धृतव्रतः पुत्रो अभूत् धृतव्रतस्था सत्यकर्मा सत्यकर्मणस्तुतिरथः यो गङ्गागतो मञ्जूषागतं तथावपिद्धं कर्णं पुत्रमवाप कर्णाद्वृषसेनः इत्येतदन्ता अङ्गवश्याम् अतश्च पुरुवंशं श्रोतुमर्हसि एते श्रीविष्णुपुराणे चतुर्थे अंशे अष्टादशोऽध्यायः अथ एकोनविंशतितमोऽध्यायः पुरुवंश श्रीपराशर उवाच पुरुर्जनमेजयस्तस्यापि प्रचिनवान् प्रचिनवतः प्रवीरः प्रवीरान् मनसूर्य मनसोश्चाभयदस्तस्यापि सद्योसुद्योर्बहुगतस्तस्यापि संयाति संयाति रहंयाति ततो रौद्राश्वः ऋतेषु कक्षेतु स्थण्डिलेषु कृतेषु जलेषु धर्मेषु धृतेषु स्थलेषु सन्नतेषु वनेषु मानामनो रौद्राश्वस्य दशपुत्रा बभूवुः